सन्धिपाठनेन सर्वे श्रान्ताः वा न किल उत्साहेन सन्ति सः एव पाठः अनुवर्तताम् इति चिन्तयन्ति न वा किन्तु प्रकृतम् अनुसरामः पुनः भविष्यति सः पाठः चिन्ता करणीया अस्ति तर्हि वयम् इदानीं हिमालयं गमिष्यामः शिवः तपः आचरन् अस्ति किल तत्र गच्छामः पार्वती शिवः यत्र तपः आचरन् आसीत् तत्र प्रतीहारभूमिम् आगतवती तत्र रक्षकः यः नन्दी आसीत् सः शङ्करं प्रार्थितवान् एवं काचित् आगता अस्ति अन्तः प्रवेशयानि किम् इति पृष्टवान् शङ्करः भ्रूक्षेपमात्रेण तस्याः प्रवेशम् अनुमतवान् तदनन्तरं पार्वती अन्तः आगतवती तदनन्तरं तस्याः सखीभ्यां प्रणिपत्य पूर्वं स्वहस्तलूनः शिशिरात्ययस्य व्यकीर्य तत्र्यम्बकपादमूले पुष्पोच्चयपल्लवभङ्गभिन्नः तस्याः सखीभ्यां प्रणिपत्य पूर्वं स्वहस्तलूनः शिशिरात्ययस्य व्यकीर्यत त्र्यम्बकपादमूले पुष्पोच्चयः पल्लवभङ्गभिन्नः पार्वती सखीभ्यां सह तत्र आगतवती अस्ति जया विजया इति तयोः नाम इति पूर्वम् उक्तमस्ति ताभ्यां सह पार्वती अन्तः आगतवती अस्ति ते सख्यौ किम् आनीतवत्यौ इति चेत् पुष्पोच्चयम् आनीतवत्यौ स्तः पुष्पोच्चयः पुष्पाणां गुच्छः पुष्पसमूहम् आनीतवत्यौ स्तः ते द्वे सख्यौ स च पुष्पोच्चयः स्वहस्तलूनः स्वहस्ताभ्यामेव अवचितः पुष्पाणि लुनीते नाम पुष्पाणाम् अवच्छेदनं करोति तदेव ताभ्यां सखीभ्यां स्वहस्तेन अवचितानि तानि पुष्पाणि अतः स्वहस्तलूनः पुष्पोच्चयः आनीतः प्रथमं प्रणिपत्य नमस्कृत्य सः पुष्पोच्चयः तत्र व्यकीर्यत शङ्करस्य पादमूले तत्र समर्पितः अभवत् पुष्पोच्चयमानीय समर्पितवत्यौ ते द्वे सः पुष्पोच्चयः कीदृशः इति चेत् शिशिरात्ययस्य पुष्पोच्चयः शिशिरात्ययः नाम शिशिरकालस्य अपगमनम् अनन्तरं कः कालः भवति वसन्तकालः भवति अतः वसन्तकालस्य पुष्पोच्चयः नाम वसन्तकाले अत्यन्तं सम्यक् यानि विकसितानि पुष्पाणि सन्ति तादृशानि पुष्पाणि इत्यर्थः अतः शिशिरात्ययस्य पुष्पोच्चयः यश्च पुष्पोच्चयः स्वहस्तलूनः स्वहस्ताभ्यामेव अवचितानि तानि पुष्पाणि सन्ति तादृशः पुष्पोच्चयः पुनः सः पल्लवभङ्गभिन्नः पल्लवभङ्गभिन्नः इत्यस्य अर्थं लिखति मल्लिनाथः पुष्पाणाम् अवचमयनसमये पल्लवाः भवन्ति किल किं वक्तव्यं कन्नडभाषायां चिगुरु इति वदामः पल्लवाः सन्ति पल्लवानामपि केचन खण्डाः तत्र अवशिष्टाः भवन्ति पल्लवभङ्गभिन्नः भिन्नः शब्दस्य अत्र तु युक्तः इत्यर्थः पल्लवखण्डसहितः पुष्पोच्चयः इत्युक्ते पुष्पाणि यदा अवचिनुमः तदा कदाचित् तस्य वृक्षस्य अथवा लतायाः पल्लवाः अपि तत्र केचन आगच्छन्ति
तेषां खण्डाः अपि तत्र स्थिताः भवन्ति। तत्सर्वं योजयित्वा तादृशपल्लवभङ्गभिन्नः शिशिरात्ययस्य पुष्पोच्चयः त्र्यम्बकपादमूले। त्र्यम्बकः ईश्वरः, त्रीणि अम्बकानि यस्य सः त्र्यम्बकः। अम्बकं नाम नेत्रं। त्रिनेत्रः यः शङ्करः अस्ति तस्य पादमूले ताभ्यां पुष्पोच्चयः व्यकीर्यत। तत्पूर्वं किं कृतम् इति चेत् प्रणिपत्य प्रथमं नमस्कारः कृतः। आगत्य प्रथमं नमस्कारं कृत्वा तदनन्तरं पुष्पोच्चयं तत्र विकीर्णवत्यौ। पुष्पोच्चयः व्यकीर्यत, कर्मणि प्रयोगः अस्ति। पुष्पोच्चयः ताभ्यां व्यकीर्यत। अन्वयः एवं वक्तव्यः, तस्याः सखीभ्यां, पार्वत्याः सखीभ्यां जयाविजयाभ्यां पूर्वम् आदौ प्रणिपत्य नमस्कारं कृत्वा अनन्तरं स्वहस्तलूनः, स्वहस्ताभ्यामेव अवचितः यः पुष्पोच्चयः, तथैव शिशिरात्ययस्य पुष्पोच्चयः, वसन्तकालस्य पुष्पाणां समूहः। शिशिरात्ययस्य पुष्पोच्चयः यश्च पल्लवभङ्गभिन्नः अस्ति, पल्लवखण्डैः सहितः अस्ति, तादृशः पुष्पोच्चयः इदानीं त्र्यम्बकपादमूले शङ्करस्य पादयोः समीपे व्यकीर्यत, समर्पितः अभवत् सः पुष्पोच्चयः। पुनः अन्वयं वदामि एकवारं। तस्याः सखीभ्यां पूर्वं प्रणिपत्य स्वहस्तलूनः पल्लवभङ्गभिन्नः शिशिरात्ययस्य पुष्पोच्चयः त्र्यम्बकपादमूले व्यकीर्यत। ज्ञाताः सर्वे शब्दाः? अन्वयः ज्ञातो वा? गच्छामः। तस्याः सखीभ्यां प्रणिपत्य पूर्वं स्वहस्तलूनः शिशिरात्ययस्य व्यकीर्यत त्र्यम्बकपादमूले पुष्पोच्चयः पल्लवभङ्गभिन्नः। ते सख्यौ पुष्पोच्चयं समर्पितवत्यौ। पार्वती किं कृतवती तदा इति चेत्, उमापि नीलालकमध्यशोभि विस्रंसयन्ती नवकर्णिकारं चकारकर्णच्युतपल्लवेन मूर्ध्ना प्रणामं वृषभध्वजाय। उमा अपि नीलालकमध्यशोभि विस्रंसयन्ती नवकर्णिकारं चकार कर्णच्युतपल्लवेन मूर्ध्ना प्रणामं वृषभध्वजाय। उमापि वृषभध्वजाय प्रणामं कृतवती। एतस्य पादवन्दनं सापि कृतवती। किं कुर्वती इति चेत् तस्याः शिरसि नवकर्णिकारपुष्पम् आसीत्। कर्णिकारं कश्चन पुष्पविशेषः। नवकर्णिकारम् आसीत्। तद् कुत्र आसीत् इति चेत् नीलालकमध्यशोभि। स्याः अत्यन्तं नीलाः अलकाः आसन्। अलकाः चूर्णकुन्तलाः, एते अलकाः आसन्। अलकानां मध्यभागे एकं नवं कर्णिकारपुष्पम् आसीत्। प्रायः शङ्करस्य नमस्कारसमये तानि पुनः मध्ये पतन्ति, तथा किमपि न भवेत् इति कृत्वा प्रथमं तद् शिथिलीकुर्वती। विस्रंसयन्ती नवकर्णिकारं, नवं कर्णिकारपुष्पं ततः निष्कासयन्ती इति अर्थं गृह्णीमः। विस्रंसयन्ती ततः शिथिलीकुर्वती इत्युक्ते पार्श्वे तद् स्थापितवती इति मन्ये। तथा कुर्वती सा अनन्तरं चकार मूर्ध्ना प्रणामं, शिरसा प्रणामं कृतवती। केवलं हस्ताभ्यां तथा न, शिरसापि सा प्रणामं कृतवती। कीदृशेन मूर्ध्ना इति चेत् कर्णच्युतपल्लवेन। पार्वती राजभवने न स्थितवती,
सा तु इदानीम् अरण्ये वासं कुर्वती अस्ति, अतः सा आभरणानि धरति चेत् कानि आभरणानि इति चेत् अरण्यलभ्यानि एव आभरणानि, पुष्पाणि पल्लवादिकमेव आभरणरूपेण धरति सा। इदानीं सा पल्लवमेव कर्णे धृतवती अस्ति। सस्यानां पल्लवमस्ति किल, तदेव कर्णाभरणरूपेण धृतवती अस्ति। तत् यदा प्रणामं कृतवती च्युतम् अभवत्। तादृशेन मूर्ध्ना, कर्णच्युतपल्लवेन मूर्ध्ना, मूर्ध्ना शिरसा, मूर्धन् शब्दः, यदा नमस्कारं कृतवती तदा कर्णे स्थितः पल्लवः च्युतः अभवत्। तादृशेन शिरसा कर्णच्युतपल्लवेन मूर्ध्ना वृषभध्वजाय प्रणामं चकार। एवं सखीभ्यां तत्र पुष्पोच्चयः समर्पितः अभवत्। पार्वती तु तस्य प्रणामं कृतवती। अतः उमा अपि, पार्वती अपि नीलालकमध्यशोभी, नीलानाम् अलकानां मध्ये शोभमानं यदस्ति नवकर्णिकारं, नूतनं कर्णिकारपुष्पं विस्रंसयन्ती ततः शिथिलीकुर्वती। तात्पर्यं गृह्णीमः, ततः प्रायः निष्कास्य अधः स्थापयन्ती इति स्यात्। अनन्तरं कर्णच्युतपल्लवेन मूर्ध्ना शिरसा, कीदृशेन शिरसा इति चेत् कर्णाभ्यां यद्धृतं पल्लवमासीत् तद् च्युतम् अभवत्। तादृशेन मूर्ध्ना शिरसा वृषभध्वजाय प्रणामं चकार। अन्वयं वदामि केवलम्, उमा अपि नीलालकमध्यशोभि नवकर्णिकारं विस्रंसयन्ती कर्णच्युतपल्लवेन मूर्ध्ना वृषभध्वजाय प्रणामं चकार। चकार कृतवती, लिट्लकार, करोति इत्यस्य चकार इति लिट्लकारे रूपं भवति। विस्रंसयन्ती, शिथिलीकुर्वती, अत्र पुष्पम् एवं बद्धं भवति, हेर् पिन् किमपि स्थापयित्वा लगयन्ति किल, तत् इदानीं हेर् पिन् नासीत् तस्याः, किमपि तत्र सम्यक् दृढतया बद्धमासीत्, तद् विस्रंसयन्ती, शिथिलीकुर्वती सा। अनन्तरं प्रणामं कृतवती, विस्रंसयन्ती। ज्ञाताः सर्वे शब्दाः? उमापि नीलालकमध्यशोभी विस्रंसयन्ती नवकर्णिकारम् चकार कर्णच्युतपल्लवेन मूर्ध्ना प्रणामं वृषभध्वजाय। वृषभध्वजः इति शङ्करस्य एकं नाम, तस्य ध्वजः नाम चिह्नं, तत्र किमस्ति, वृषः अस्ति, अतः वृषध्वजः वृषभध्वजः इति शङ्करस्य अन्यत् नाम। अनन्तरं नमस्कारं कृतवती पार्वती, आगत्य शङ्करं नमस्कृतवती। कश्चन जनः आगत्य पादौ गृहीत्वा नमस्कारं करोति चेत् किं करणीयम्? आशीर्वादः करणीयः एव। अतः इदानीं सा नमस्कारं कृतवती अस्ति, किं वदति परमेश्वरः इति चेत् अनन्यभाजं पतिमाप्नुहीति सा तथ्यमेवाभिहिता भवेन न हीश्वरव्याहृतयः कदाचित् पुष्णन्ति लोके विपरीतमर्थम्। अनन्यभाजं पतिम् आप्नुहि इति सा तथ्यमेव अभिहिता भवेन न हि ईश्वरव्याहृतयः कदाचित् पुष्णन्ति लोके विपरीतम् अर्थम्। पार्वती नमस्कारं कृतवती, युवतिः अस्ति, विवाहार्थं सन्नद्धा युवतिः नमस्कारं कृतवती। कः उत्तमः आशीर्वादः भवितुमर्हति इति चेत् पतिमाप्नुहि। कीदृशं पतिम् इति चेत् अनन्यभाजं पतिम् आप्नुहि। अन्यया सह तस्य पत्युः विभागः न भवेत्, नाम सपत्नी कदापि न भवेत्। तादृशं पतिम्
ಅನನ್ಯಭಾಜಂ ಪತಿಂ ಆಪ್ನುಹಿ. ಈಶ್ವರಃ ಶಂಕರಃ ಕಥಂ ಆಶೀರ್ವಾದಂ ಕೃತವಾನ್ ಇತಿ ಚೇತ್ ಅನನ್ಯಭಾಜಂ ಪತಿಂ ಆಪ್ನುಹಿ. ನಾಮ ಅನ್ಯ ಭಾಗಿನಿ ಯತ್ರ ನಾಸ್ತಿ ತಾದೃಶಂ ಪತಿಮೇವ. ಇತ್ಯುಕ್ತೆ ಯಸ್ಯ ಪತ್ಯುಃ ಏಕಮಾತ್ರಂ ಪತ್ನಿ ಭವತಿ ಸ್ಯಾತ್ ತಾದೃಶಿ ಅನನ್ಯಭಾಜಂ ಪತಿಂ ಆಪ್ನುಹಿ. ಪ್ರಾಪ್ನುಹು ಇತಿ ಭವೇನ ಸಾ ತಥ್ಯಮೇವ ಅಭಿಹಿತ. ಸತ್ಯಮೇವ ಯಥಾರ್ಥತೆಯ ತೇನ ಅಭಿಹಿತ ಉಕ್ತ ಅಭವತ್. ನಾಮ ತಾದೃಶಮೇವ ಪತಿಂ ತಮೇವ ಸಾ ಅಗ್ರೆ ಪ್ರಾಪ್ಸ್ಯತಿ ಇತ್ಯರ್ಥಃ. ಸಾ ಏವಂ ಅಭಿಹಿತಾ ಅಭವತ್. ಅಭಿಹಿತಾ ಉಕ್ತ ಕೇನ ಇತಿ ಚೇತ್ ಭವೇನ ಶಂಕರೇಣ ಸಾ ಏವಂ ಉಕ್ತಾ ಅಭವತ್. ಕಾಳಿದಾಸ ಏಕಾಂ ಪಂಕ್ತಿಮತ್ರ ಯೋಜಯತಿ ಅನಂತರಂ ಈಶ್ವರವ್ಯಾಹೃತಯಃ ಯೇ ಈಶ್ವರಾಃ ಸಂತಿ ಅತ್ಯಂತಂ ಸಮರ್ಥಾಃ ದಕ್ಷಾಃ ಯೇ ಸಂತಿ ಈಶ್ವರಾಃ ತೇಷಾಂ ವ್ಯಾಹೃತಯಃ. ವ್ಯಾಹೃತಿಃ ವಚನಂ. ಅತಃ ತೇಷಾಂ ವಚನಾನಿ ಯಾನಿ ಸಂತಿ ತಾನಿ ಕದಾಪಿ ವಿಪರೀತಂ ಅರ್ಥಂ ನ ಪುಷ್ಣಂತಿ. ನಾಮ ಯಥಾ ಉಕ್ತಂ ತಥೈವ ಸಂಭವತಿ. ಯದುಕ್ತಮಸ್ತಿ ತಸ್ಯ ವಿಪರೀತಃ ಅರ್ಥಃ ನ ಭವತಿ. ಉತ್ತಮಂ ಪತಿಂ ಪ್ರಾಪ್ನೋತು ಇತಿ ಉಪದೇಶಃ ಆಶೀರ್ವಾದಂ ದದಾತಿ, ದುಷ್ಟಂ ಪತಿಂ ಪ್ರಾಪ್ನೋತಿ ತಥಾ ನ. ಈಶ್ವರಾಣಾಂ ವ್ಯಾಹೃತಯಾಃ ಸಂತಿ ತಾಃ ಕದಾಪಿ ವಿಪರೀತಂ ಅರ್ಥಂ ನ ಪುಷ್ಣಂತಿ. ಪುಷ್ಣಂತಿ ಇತ್ಯಸ್ಯ ಬೋಧಯಂತಿ ಇತಿ ಅರ್ಥಃ. ಈಶ್ವರಾಣಾಂ ವ್ಯಾಹೃತಯಃ ನಮ್ಮ ಜ್ಯೇಷ್ಠಾನಾಂ ಶ್ರೇಷ್ಠಾನಾಂ ವ್ಯಾಹೃತಯಃ ವಚನಾನಿ ಕದಾಪಿ ವಿಪರೀತಂ ಅರ್ಥಂ ನ ಪುಷ್ಣಂತಿ ನ ಬೋಧಯಂತಿ. ಯಥಾರ್ಥಮೇವ ಬೋಧಯಂತಿ. ಅತಃ ಏವ ಸಾ ತಾದೃಶಮೇವ ಪತಿಂ ಇಮಮೇವ ಶಂಕರಂ ಅಗ್ರೆ ಪ್ರಾಪ್ಸ್ಯತಿ. ಅತಃ ಅಸ್ಮಿನ್ ಪದ್ಯೆ ವಾಕ್ಯದ್ವಯಮಸ್ತಿ. ಅನನ್ಯಭಾಜಂ ಪತಿಂ ಆಪ್ನುಹಿ ಇತಿ ಸಾ ಭವೇನ ತಥ್ಯಮೇವ ಅಭಿಹಿತ. ಅಭಿಹಿತ ಉಕ್ತ ಇತಿ ಏಕಂ ವಾಕ್ಯಂ. ದ್ವಿತೀಯಂ ವಾಕ್ಯಂ ಈಶ್ವರವ್ಯಾಹೃತಯಃ ಕದಾಚಿತ್ ಲೋಕೆ ವಿಪರೀತಂ ಅರ್ಥಂ ನ ಪುಷ್ಣಂತಿ. ವಿಪರೀತಂ ಅರ್ಥಂ ಕದಾಪಿ ನ ಬೋಧಯಂತಿ. ಸಮೀಚೀನಮೇವ ಅರ್ಥಂ ಬೋಧಯಂತಿ ಇತ್ಯರ್ಥಃ. ಜ್ಞಾತಾಃ ಸರ್ವೇ ಶಬ್ದಾಃ? ಅನ್ವಯಃ ಜ್ಞಾತಃ? ಪೃಚ್ಛತು ಭಗಿನಿ. ನ ಹಿ ಈಶ್ವರಾಣಾಂ ಇತ್ಯಸ್ತಿ ಕಿಲ. ನ ಹಿ ಈಶ್ವರಾಣಾಂ ಶಬ್ದದ್ವಯಂ. ಈಶ್ವರಾಣಾಂ ವ್ಯಾಹೃತಯಃ ಶ್ರೇಷ್ಠಾನಾಂ ವಚನಾನಿ ಕದಾಚಿದಪಿ ವಿಪರೀತಂ ಅರ್ಥಂ ನ ಪುಷ್ಣಂತಿ. ಪುಷ್ಣಂತಿ ಇತ್ಯುಕ್ತೆ ಬೋಧಯಂತಿ. ಅತಃ ಶ್ರೇಷ್ಠಾನಾಂ ವಚನಾನಿ ಕದಾಪಿ ಅನ್ಯಥಾ ಅರ್ಥಂ ನ ಬೋಧಯಂತಿ. ಯಥಾ ಉಕ್ತಂ ತಥೈವ ಸಾರ್ಥಕಾನಿ ಭವಂತಿ ಇತಿ ವಚನಾನಿ ಇತಿ ತಾತ್ಪರ್ಯ. ಜ್ಞಾತಂ? ಅನನ್ಯಭಾಜಂ ಪತಿಮಾಪ್ನುಹೀತಿ ಸಾ ತಥ್ಯಮೇವಾಭಿಹಿತಾ ಭವೇನ ನ ಹೀಶ್ವರವ್ಯಾಹೃತಯಃ ಕದಾಚಿತ್ ಪುಷ್ಣಂತಿ ಲೋಕೆ ವಿಪರೀತಮರ್ಥಂ. ಯದಾ ಸಂಕ್ಷೇಪಕರಣಸಮಯೇ ಇತ್ಯುಕ್ತೆ ತತಃ ಶ್ಲೋಕಾನ್ ಚಿತ್ವಾ ಅತ್ರ ಸ್ಥಾಪಿತಾನಿ. ಇದಾನಿಂ ಪಶ್ಯಾಮಿ ಮಧ್ಯೆ ಶ್ಲೋಕದ್ವಯಂ ಮಯಾ ಪರಿತ್ಯಕ್ತम्. ಇತ್ಯುಕ್ತೆ आवश्यकम् अस्ति चेत् उत्तममासीत्. केवलं वदामि, तयोः श्लोकयोः तात्पर्यं वदामि केवलं, भवतां विस्तरेण नावश्यकम्. एवं करणसमये अयं मन्मथः आसीत् किल, सः किं कुर्वन् आसीत् इति चेत् सः पार्श्वे एव आगत्य स्थितः आसीत्. सः कामस्तु बाणावसरं प्रतीक्ष्य, वक्तुं शक्यते वा अथवा अहं वदामि पर्याप्तं. पतङ्गवद्वह्निमुखं विविक्षुः उमासमक्षं हरबद्धलक्ष्यः शरासनज्यां मुहुराममर्ष. तस्मिन् समये मन्मथः इदानीं पुरतः आगतः आसीत्. सः बाणावसरं प्रतीक्षमाणः आसीत्. कस्मिन् समये बाणस्य प्रयोगं करोमि, उचितः समयः कदा इति सः बाणस्य प्रयोगार्थं सः अवसरं प्रतीक्षमाणः आसीत्.
कालिदासः लिखति कथमिव इति चेत् वह्निमुखं विविक्षुः पतङ्गः इव. कश्चन पतङ्गः अस्ति, सः कदा वह्निं प्रविशामि, वह्निं प्रविशति चेत् किं भवति, सः दग्धः भवति. एवमेव मन्मथः कदा दग्धः भवेयम् इति वत् सः वह्निं प्रविशन् कश्चन पतङ्गः इव सः अपि अवसरं प्रतीक्षमाणः स्थितः आसीत् मन्मथः. उमासमक्ष्यं हरबद्धलक्षः. उमायाः पुरतः एव शिरसि शरसन्धानं कृत्वा, लक्ष्यं किमिति चेत् शङ्करः एव. अतः हरबद्धलक्ष्यः सः शरासनज्यां मुहुः आममर्ष. शरासनं धनुः, धनुषः ज्या अस्ति किल, मौर्वी अस्ति, रज्जुः अस्ति, तां रज्जुं सः पुनः पुनः आमृष्टवान्. इदानीं करोमि करोमि इति प्रतीक्षमाणः अस्ति. कदा करोमि इति सः प्रतीक्षमाणः अस्ति. कः? मन्मथः. अग्रेपि एकं पद्यमस्ति, अत्र नागतम्. इदानीं पार्वती किं कृतवती इति चेत् सखीभ्यां पुष्पोच्चयः अर्पितः. पार्वती नमस्कारं कृतवती. अनन्तरम् अथोपनिन्ये गिरिशाय गौरी तपस्विने ताम्ररुचाकरेण विशोषितां भानुमतो मयूखैः मंदाकिनी पुष्करबीजमालाम्. पार्वती शङ्कराय किं समर्पितवती इति चेत् एकां मालिकां समर्पितवती. मालिका नाम यत्र बीजानि सन्ति. यतयः सामान्यतः जपादिकं कुर्वन्ति चेत् रुद्राक्षमालाम् अथवा तुलसीमणिमालां तादृशमालानाम् उपयोगं कुर्वन्ति. शङ्करः किं कुर्वन् अस्ति इदानीं? तपः कुर्वन् अस्ति. अतः तपसः अनुष्ठाने आनुकूल्यं भवति इति कृत्वा सा एकां मालाम् आनीतवती अस्ति. कां मालाम् इति चेत् मन्दाकिनी पुष्करबीजमालाम्. मन्दाकिन्यां गङ्गानद्यां यानि पुष्कराणि कमलानि विकसितानि भवन्ति तेषां बीजानि सङ्गृह्य सा मालां ग्रथितवती अस्ति. अतः मन्दाकिनी पुष्करबीजमालां सा भानुमतौ विशोषिताम्. इत्युक्ते प्रथमं तानि बीजानि सङ्गृह्य सूर्यातपे तानि शोषयति. तदनन्तरं शुष्काणि भवन्ति किल, तदा मालारूपेण उपयोक्तुं कर्तुं शक्यते. अतः तादृशीं मालां, तादृशमन्दाकिनी पुष्करबीजमालां सा पार्वती इदानीम् उपनिन्ये. कीदृशेन हस्तेन इति चेत् ताम्ररुचाकरेण. तस्याः हस्तः कीदृशः इति चेत् ताम्रवर्णयुक्तः हस्तः. तादृशेन ताम्ररुचाकरेण सा समर्पितवती, उपनिन्ये समर्पितवती. मन्मथः समयं प्रतीक्षमाणः अस्ति. पार्वती इदानीं शङ्कराय मन्दाकिनी पुष्करबीजमालाम् उपनिन्ये अर्पितवती. तदा सा आगत्य तादृशीं मालां पुरतः संस्थापितवती. शङ्करः किं कृतवान् इति चेत् प्रतिग्रहीतुं प्रणयिप्रियत्वात् त्रिलोचनस्ताम् उपचक्रमे च सम्मोहनं नाम च पुष्पधन्वा धनुष्यमोघं समधत्तसायकम्. प्रतिग्रहीतुं प्रणयिप्रियत्वात् त्रिलोचनः ताम् उपचक्रमे. सा इदानीम् आगत्य पुष्पमालां न बीजमालां, मन्दाकिनी किमस्ति, पुष्करबीजमालाम् अर्पितवती अस्ति. तां पुष्पमालां ग्रहीतुं सः उद्युक्तः अभवत्. किमर्थम् उद्युक्तः भवति इति चेत् सः शङ्करः प्रणयिप्रियः अस्ति. प्रणयिनः ये सन्ति, तस्य प्रियजनाः ये सन्ति, तेषु सर्वेषु सोऽपि प्रियः भवति. पार्वती तस्य प्रणयीजनः अस्ति. अतः प्रणयिप्रियः सः शङ्करः प्रणयिप्रियत्वादेव तां प्रतिग्रहीतुं, तां नाम मालां, बीजमालां प्रतिग्रहीतुं सः त्रिलोचनः उपचक्रमे उद्युक्तः अभवत्. पार्वती मालां समर्पितवती अस्ति, पुरतः स्थापितवती. शङ्करः तां मालां ग्रहीतुम् उद्युक्तः अभवत्.
ಏತಸ್ಯ ಕ್ಷಣಸ್ಯೈವ ಪ್ರತೀಕ್ಷಾಂ ಕುರ್ವನ್ನಾಸೀತ್ ಮನ್ಮಥಃ ಸಹ ಝಟಿತಿ ಸಹ ಸಮ್ಮೋಹನಂ ನಾಮ ಚ ಪುಷ್ಪಧನ್ವ ಧನುಷ್ಯಮೋಘಂ ಸಮಧತ್ತ ಸಾಯಕಂ. ಪುಷ್ಪಧನ್ವಾ ಪುಷ್ಪಧನ್ವಾ ಮನ್ಮಥಃ ಸಹ ಸಮ್ಮೋಹನಂ ನಾಮ ಸಾಯಕಂ. ಸಾಯಕಂ ಬಾಣಂ, ಸಾಯಕಃ ಬಾಣಃ, ಏಕಂ ಬಾಣಂ, ತಸ್ಯ ಬಾಣಸ್ಯ ನಾಮ ಕಿಮಿತಿ ಚೇತ್ ಸಮ್ಮೋಹನಂ. ಸಮ್ಮೋಹನಂ ನಾಮ ಸಾಯಕಂ. ಯಶ್ಚ ಬಾಣಃ ಅಮೋಘಃ ಅಸ್ತಿ. ಮೋಘಃ ನಾಮ ವ್ಯರ್ಥಃ ಇತ್ಯರ್ಥಃ. ಯಹ ಬಾಣಃ ಕದಾಪಿ ವ್ಯರ್ಥಃ ನ ಭವತಿ. ಅಮೋಘಃ ಬಾಣಃ ಅಸ್ತಿ. ಅತಃ ಅಮೋಘಂ ಸಾಯಕಂ ಸಹ ಸಮಧತ್ತ, ಗೃಹೀತವಾನ್ ಪ್ರಯುಕ್ತವಾನ್ ಇತ್ಯರ್ಥಃ. ಸಮಧತ್ತ ಸಾಯಕಂ ಬಾಣಂ ಪ್ರಯುಕ್ತವಾನ್ एव. अतः अस्मिन् श्लोके वाक्यद्वयमस्ति. प्रथमं वाक्यमस्ति प्रणयिप्रियत्वात् त्रिलोचनः तां बीजमालामित्यस्य तां प्रतिग्रहीतुम् उपचक्रमे उद्युक्तः अभवत् इति एकं वाक्यं. द्वितीयं वाक्यमस्ति पुष्पधन्वा सम्मोहनं नाम अमोघं सायकं धनुषि समधत्त. द्वितीयं वाक्यं बाणे सह धनुषि बाणं योजितवान्, प्रयुक्तवान् इत्यपि तात्पर्यम्. समधत्त प्रयुक्तवान्, धनुषि बाणं योजितवान्, अनन्तरं प्रयोगमपि कृतवान् इति अर्थः ग्रहीतव्यः. सर्वे शब्दाः ज्ञाताः? प्रणयिप्रियत्वात् शङ्करः किमर्थं सा किञ्चित् स्थापितवती, किमर्थं सः गृहीतवान् इति चेत् ईश्वरः तस्य प्रणयिनः जनाः ये सन्ति तेषु सर्वेषु सः प्रियः अस्ति. इदानीं पार्वती तम् इच्छति, इत्युक्ते प्रियः शङ्करः इति चिन्तयति. प्रियः नाम तया दृष्ट्या न, शङ्करस्य एते सर्वेपि जनाः प्रणयिनः सन्ति, तेषु सः वत्सलः अस्ति, प्रियः अस्ति. प्रणयिप्रियत्वात् कारणात् सः शङ्करः तद् ग्रहीतुम् उद्युक्तः अभवत्. प्रियाः जनाः किमपि समर्पयन्ति चेत् मास्तु इति वक्तुं शक्यते वा? प्रणयिप्रियः अस्ति, तस्मात् कारणात् सः तद् प्रतिग्रहीतुम् उद्युक्तः अभवत्. एतमेव क्षणं प्रतीक्षमाणः सः मन्मथः सायकं बाणं सः इदानीं समधत्त, प्रयुक्तवान्. कुत्र इति चेत् धनुषि. कीदृशं बाणम् इति चेत् अमोघं बाणं सः इदानीं समधत्त. पठामः. प्रतिग्रहीतुं प्रणयिप्रियत्वात् त्रिलोचनस्तामुपचक्रमे च सम्मोहनं नाम च पुष्पधन्वा धनुष्यमोघं समधत्त सायकम्. पुष्पमेव धनुः यस्य सः पुष्पधनुः, पुष्पधन्वा इति रूपं भवति. शार्ङ्गधन्वा इति विष्णोः नाम अस्ति. शार्ङ्गं धनुः यस्य सः शार्ङ्गधन्वा इति भवति. अनन्तरं सः बाणं प्रयुक्तवान्. परिणामः कीदृशः जातः इति चेत् हरस्तु किञ्चित् परिलुप्तधैर्यः चन्द्रोदयारम्भ इवाम्बुराशिः उमामुखे बिम्बफलाधरोष्ठे व्यापारयामास विलोचनानि. हरः तु किंचित् परिलुप्तधैर्यः चंद्रोदयारंभे इव अंबुराशिः उमामुखे बिंबफलाधरोष्ठे व्यापारयामास विलोचनानि. मन्मथस्य बाणः कीदृशः? अमोघः इति विशेषणं दत्तमस्ति. स बाणस्य प्रयोगं करोति चेत् सः व्यर्थः न भवत्येव. अमोघः सायकः अस्ति. अतः शङ्करे अपि प्रभावम् अजनयत् सः बाणः. तस्मात् कारणात् सः भगवान् परमेश्वरः किञ्चित् परिलुप्तधैर्यः अभवत्. तस्य यद्धैर्यमासीत् धैर्ये किञ्चित् कश्चन भागः परिलुप्तः अभवत्.
ಕಿಂಚಿತ್ ಪರಿಲುಪ್ತ ಧೈರ್ಯ ಸಹ ಹರಸ್ತು ಕಿಂಚಿತ್ ಪರಿಲುಪ್ತ ಧೈರ್ಯ ಕಥಮಭವತಿ ಇತಿ ಚೇತ್ ಚಂದ್ರೋದಯಾರಂಭ ಇವಾಂಬುರಾಶಿ ಅಂಬುರಾಶಿ ನಾಮ ಸಮುದ್ರ ಅತ್ಯಂತಂ ಗಭೀರಃ ಭವತಿ ಕದಾಚಿತ್ ತರಂಗಾः ಸಂತಿ ಚೇದಪಿ ಮಹಾನ್ ಕೋಲಾಹಲः ನ ಭವತಿ ಸಮುದ್ರः ಗಂಭೀರः ಭವತಿ किन्तु चंद्रोदयारंभे समुद्रः क्षुभ्यति समुद्रे क्षोभः भवति यथा चंद्रोदयारंभे अंबुराशिः क्षोभं प्राप्नोत् तद्वदेव इदानीं मन्मथस्य बाणप्रयोगेण शङ्करः अपि किञ्चित् धैर्यलोपं प्राप्तवान् हरस्तु किञ्चित् परिलुप्तधैर्यः अभवत् सः कथमिव इति चेत् चंद्रोदयारंभे अंबुराशिः इव चंद्रोदयस्य आरंभकाले समुद्रः इव तथा परिलुप्तधैर्यः सः किं कृतवान् इति चेत् उमामुखे विलोचनानि व्यापारयामास उमायाः अस्याः पार्वत्याः मुखे सा लोचनानि व्यापारयामास सर्वे वयं सर्वेपि चेत् लोचनयोः व्यापारं कुर्मः द्विवचनमेव सामान्यतः किन्तु ईश्वरः अस्ति लोचनानि किमर्थं तस्य कति नेत्राणि त्रीणि नेत्राणि सन्ति अतः सः विलोचनानि व्यापारयामास कुत्र इति चेत् उमामुखे तत्रापि पूर्णतः मुखे नास्ति तत्रापि बिम्बफलाधरोष्ठे बिम्बफलसदृश अधरोष्ठः अस्ति बिम्बफलं किं वक्तव्यम् आङ्ग्लभाषायां भवतां भाषायां किं वक्तव्यं कन्नडभाषायां तोण्डे हण्णु इति उच्यते तत्सदृश अधरोष्ठः अस्ति तत्र बिम्बफलाधरोष्ठे सः इदानीं लोचनानि व्यापारयामास तदेव तदेव उमामुखे पार्वत्याः मुखे तत्रापि विशिष्य कस्मिन् भागे इति चेत् बिम्बफलसदृशे अधरोष्ठे सः इदानीं विलोचनानि त्रीणि अपि लोचनानि तत्र व्यापारयामास प्रवर्तितवान् दृष्टिं तत्र प्रसारितवान् इति तात्पर्यं तर्हि अन्वयः कथं वक्तव्यः इति चेत् मन्मथस्य बाणप्रयोगकारणतः हरस्तु शङ्करस्तु किंचित परिलुप्त धैर्य किंचित धैर्यस्य लोपं प्राप्य यस्य धैर्यलोपः जातः तादृशः भूत्वा किंचित परिलुप्त धैर्यः हरः कः इव इति चेत् चंद्रोदयारंभे अंबुराशिः इव सः हरः उमामुखे तत्रापि बिम्बफलाधरोष्ठे विलोचनानि व्यापारयामास पुनः अन्वयं वदामि हरस्तु किंचित् परिलुप्तधैर्यः चंद्रोदयारंभे अंबुराशिः इव उमामुखे बिम्बफलाधरोष्ठे विलोचनानि व्यापारयामास व्यापारयामास प्रवर्तितवान् दृष्टिं प्रसारयामास हरस्तु किंचित् परिलुप्तधैर्यः चंद्रोदयारंभ इवांबुराशिः उमामुखे बिम्बफलाधरोष्ठे व्यापारयामास विलोचनानि सकृत दृष्टिक्षेपं कृतवान् किन्तु सः झटिति ज्ञातवान् ओ किमपि प्रवृत्तमस्ति मनसि कश्चन विकारः उत्पन्नः अभवत् किल तद् सः झटिति ज्ञातवान् अतः वदति अथेन्द्रियक्षोभमयुग्मनेत्रः पुनर्वशित्वात् बलवन्निगृह्य हेतुं स्वचेतो विकृतेर्दिदृक्षुः दिशामुपान्तेषु ससर्ज दृष्टिम् अथ इन्द्रियक्षोभम् अयुग्मनेत्रः पुनः
ವಶಿತ್ವಾತ್ ಬಲವತ್ ನಿಗೃಹ್ಯ ಹೇತುಂ ಸ್ವಚೇತೋ ವಿಕೃತೇಃ ದಿದೃಕ್ಷು ದಿಶಾಂ ಉಪಾಂತೇಷು ಸಸರ್ಜ ದೃಷ್ಟಿಂ. ಇದಾನೀಂ ಶಂಕರಸ್ಯ ಮನಸಿ ಏಕವಾರಂ ಇಂದ್ರಿಯಾಣಾಂ ಕ್ಷೋಭಃ ಜಾತಃ. ಶಂಕರಃ ಸಹ ಇದಾನೀಂ ಉಮಾಯಾಃ ಮುಖೆ ಬಿಂಬಫಲಾಧರೋಷ್ಟೇ ಸಹ ದೃಷ್ಟಿಂ ಪ್ರಸಾರಯಾಮಾಸ ಇತಿ ಚೇತ್ ಮನಸಿ ಕ್ಷೋಭಃ ಉತ್ಪನ್ನः अस्ति इत्यर्थः. ಸಾದೃಶಃ ಸಹ ಇಂದ್ರಿಯಕ್ಷೋಭಂ ಝಟಿತಿ ಸಹ ಬಲವತ್ ನಿಗೃಹೀತವಾನ್, ಪ್ರಯತ್ನೇನ ನಿಗೃಹೀತವಾನ್. ಕಿಮರ್ಥಮಿತಿ ಚೇತ್ ವಶಿತ್ವಾತ್, ಸಹ ವಶೀ ಅಸ್ತಿ. ವಶೇ ಹಿ ಯಸ್ಯ ಇಂದ್ರಿಯಾಣಿ ತಸ್ಯ ಪ್ರಜ್ಞಾ ಪ್ರತಿಷ್ಠಿತಾ ಇತ್ಯಸ್ತಿ ಕಿಲ. ಯಸ್ಯ ಇಂದ್ರಿಯಾಣಿ ವಶೇ ಸಂತೆ ಸಹ ವಶೀ ಇತಿ ಕಥ್ಯತೆ. ಇಂದ್ರಿಯ ನಿಗ್ರಹವಾನ್ ಇತ್ಯರ್ಥಃ. ವಶಿತ್ವಾ ಇಂದ್ರಿಯ ನಿಗ್ರಹ ಸಾಮರ್ಥ್ಯವಶಾತ್ ಸಹ ಕಃ ಶಂಕರಃ ಅಯುಗ್ಮನೇತ್ರಃ. ಯುಗ್ಮಂ ನಾಮ ದ್ವಯಂ ನೇತ್ರಂ ನ ತಸ್ಯ. ಕತಿ ನೇತ್ರಾಣಿ? ತ್ರೀಣಿ ನೇತ್ರಾಣಿ. ವಿಷಮನೇತ್ರಃ ಸಹ. ಅತಃ ಅಯುಗ್ಮನೇತ್ರಃ ಶಂಕರಃ ವಶಿತ್ವಾತ್ ಇಂದ್ರಿಯಕ್ಷೋಭಂ ಬಲವತ್ ನಿಗೃಹೀತವಾನ್. ಅನಂತರಂ ಸಹ ಅಗ್ರೆ ನ ಪ್ರವೃತ್ತಃ ಬಲವತ್ ಸಹ ಇಂದ್ರಿಯಕ್ಷೋಭಂ ನಿಗೃಹ್ಯ ತದನಂತರಂ ಚಿಂತಿತವಾನ್, ಮಮ ಮನಸಿ ಏತಾದೃಶಃ ವಿಕಾರಃ ಕಥಂ ಉತ್ಪನ್ನಃ ಅಭವತ್, ತಸ್ಯ ಹೇತುಃ ಕಃ? ಹೇತುಃ ಕಾರಣಂ ಸಹ ಹೇತುಂ ಸ್ವಚೇತೋ ವಿಕೃತೇಃ ಸ್ವಸ್ಯ ಚೇತಸಃ ವಿಕಾರಸ್ಯ. ವಿಕೃತಿಃ ವಿಕಾರಃ. ಸ್ವಚೇತೋ ವಿಕೃತೇಃ ಸ್ವಸ್ಯ ಮನಸಃ ವಿಕಾರಸ್ಯ ಹೇತುಂ ದಿದೃಕ್ಷುಃ ದ್ರಷ್ಟುಮಿಚ್ಛುಃ. ಮಮ ಮನಸಿ ಏತಾದೃಶಃ ವಿಕಾರಃ ಉತ್ಪನ್ನಃ ಅಭವತ್ ಕಿಲ, ತಸ್ಯ ಕಾರಣಂ ಕಿಮಸ್ತಿ? ತದ್ ಕಾರಣಂ ದ್ರಷ್ಟುಂ ಇಚ್ಛುಃ. ಕಾರಣಂ ದಿದೃಕ್ಷುಃ ಸಹ ದಿಶಾಮುಪಾಂತೇಷು ದೃಷ್ಟಿಂ ಸಸರ್ಜ. ಸಹ ದಿಶಾಂ ಕೋಣೇಷು ಸರ್ವತ್ರ ದಿಕ್ಷು ಸರ್ವತ್ರ ಸಹ ದೃಷ್ಟಿಂ ಪ್ರಸಾರಿತವಾನ್. ಕಿಮಪಿ ಕಾರಣಮಸ್ತಿ, ಅನ್ಯಥಾ ಮಮ ಮನಃ ಏವಂ ಕ್ಷುಬ್ಧಂ ನ ಭವತಿ. ಮಮ ಇದಾನಿಂ ಇಂದ್ರಿಯ ವಿಕಾರಃ ಜಾತಃ ಯದಸ್ತಿ ತದರ್ಥಂ ಪ್ರಬಲಂ ಕಿಂಚನ ಕಾರಣಮಸ್ತಿ. ತತ್ ಕಾರಣಂ ಕಿಂ ಸ್ಯಾತ್ ತದ್ ಪಶ್ಯಾಮಿ ಇತಿ ಸಹ ದಿಶಾಮಂತೇಷು ಸಹ ದೃಷ್ಟಿಂ ಪ್ರಸಾರಿತವಾನ್. ಅತಃ ಅಥ ಅಯುಗ್ಮನೇತ್ರಃ ಶಂಕರಃ ವಶಿತ್ವಾತ್ ಸ್ವಯಂ ವಶೀ ಅಸ್ತಿ. ತಸ್ಮಾತ್ ಕಾರಣಾತ್ ವಶಿತ್ವಾತ್ ಇಂದ್ರಿಯಕ್ಷೋಭಂ ಬಲವತ್ ನಿಗೃಹ್ಯ. ಅತ್ಯಂತಂ ಪ್ರಯತ್ನೇನ ಇಂದ್ರಿಯಕ್ಷೋಭಂ ನಿಗೃಹ್ಯ ಬಲವತ್ ನಿಗೃಹ್ಯ ಸಹ ಸ್ವಚೇತೋ ವಿಕೃತೇಃ ಸ್ವಸ್ಯ ಮನಸಃ ವಿಕಾರಸ್ಯ. ಸ್ವಚೇತೋ ವಿಕೃತೇಃ ಹೇತುಂ ಕಾರಣಂ ದಿದೃಕ್ಷುಃ ದ್ರಷ್ಟುಮಿಚ್ಛುಃ ಸನ್ ದಿಶಾಮುಪಾಂತೇಷು ದಿಶಾಂ ಕೋಣೇಷು ಸರ್ವತ್ರಾಪಿ ಸಹ ದೃಷ್ಟಿಂ ಸಸರ್ಜ ದೃಷ್ಟಿಂ ಪ್ರಸಾರಿತವಾನ್. ದಿಶಾಂ ಕೋಣೇಷು ಸರ್ವತ್ರ ಸಹ ಸ್ವಕೀಯಾಂ ದೃಷ್ಟಿಂ ಪ್ರಸಾರಿತವಾನ್. ಪುನಃ ಅನ್ವಯಂ ವದಾಮಿ. ಅಥ ಅಯುಗ್ಮನೇತ್ರಃ ವಶಿತ್ವಾತ್ ಇಂದ್ರಿಯಕ್ಷೋಭಂ ಬಲವತ್ ನಿಗೃಹ್ಯ ಪುನಃ ಸ್ವಚೇತೋ ವಿಕೃತೇಃ ಹೇತುಂ ದಿದೃಕ್ಷುಃ ದಿಶಾಂ ಉಪಾಂತೇಷು ದೃಷ್ಟಿಂ ಸಸರ್ಜ. ಅನ್ವಯಃ ಜ್ಞಾತೋ ವಾ? ಸರ್ವೇ ಶಬ್ದಾಃ ಜ್ಞಾತಾಃ? ಅಥೇಂದ್ರಿಯಕ್ಷೋಭಮಯುಗ್ಮನೇತ್ರಃ ಪುನರ್ವಶಿತ್ವಾತ್ ಬಲವನ್ನಿಗೃಹ್ಯ ಹೇತುಂ ಸ್ವಚೇತೋ ವಿಕೃತೇರ್ದಿದೃಕ್ಷುಃ ದಿಶಾಮುಪಾಂತೇಷು ಸಸರ್ಜ ದೃಷ್ಟಿಂ. ಕಿಂ ಕಾರಣಂ ಕಿಮಸ್ತಿ ಇತಿ ಸಹ ಸರ್ವತ್ರ ದೃಷ್ಟಿಂ ಪ್ರಸಾರಿತವಾನ್. ಪುರತಃ ಕಃ ಅಸ್ತಿ? ಅಯಂ ಮನ್ಮಥಃ ಅಸ್ತಿ. ಕಥಮಸ್ತಿ ಸಹ ಇತಿ ಚೇತ್ ಸದಕ್ಷಿಣಾಪಾಂಗನಿವಿಷ್ಟಮುಷ್ಟಿಂ
ನತಾಂ ಸಮಾಕುಂಚಿತ ಸವ್ಯಪಾದಂ ದದರ್ಶ ಚಕ್ರೀಕೃತ ಚಾರು ಚಾಪಂ ಪ್ರಹರ್ತುಮಭ್ಯುದ್ಯತಮಾತ್ಮಯೋನಿಂ ಅಭ್ಯುದ್ಯತಂ ಸಮೀಚೀನಂ ಸಹ ದಕ್ಷಿಣಾಪಾಂಗನಿವಿಷ್ಟಮುಷ್ಟಿಂ ನತಾಂಸಂ ಆಕುಂಚಿತಸವ್ಯಪಾದಂ ದದರ್ಶ ಚಕ್ರೀಕೃತಚಾರುಚಾಪಂ ಪ್ರಹರ್ತುಂ ಅಭ್ಯುದ್ಯತಂ ಆತ್ಮಯೋನಿಂ. ಮನ್ಮಥಃ ವಸ್ತುತಃ ಇತೋಪಿ ನ ಪ್ರಹೃತವಾನ್, ಸಹ ಧನುಷಿ ಸಾಯಕಂ ಸಹ ಯೋಜಿತವಾನ್ ತಾವದೇವ, ತಾವತಾ ಏವಂ ಪರಿಣಾಮಃ ಜಾತಃ ಅಸ್ತಿ. ಇದಾनीं ಸಹ ಪಶ್ಯನ್ ಅಸ್ತಿ, ಕುತ್ರ ಅಸ್ತಿ ಸಹ, ಪುರತಃ ಏವ ಮನ್ಮಥಃ ಅಸ್ತಿ. ಸಹ ದಕ್ಷಿಣಾಪಾಂಗನಿವಿಷ್ಟಮುಷ್ಟಿಃ ಅಸ್ತಿ. ಚಿಂತನಂ ಕುರ್ವಂತು, ಧನುಷಃ ಪ್ರಯೋಗಃ ಕರಣೀಯಃ ಚೇತ್ ವಾಮಹಸ್ತೇನ ಏವಂ ಧನುಃ ಗೃಹ್ಣಂತಿ. ತಥೈವ ಧನುಷಃ ಜ್ಯಾ ಅಸ್ತಿ, ಜ್ಯಾಯಾಂ ಶರಸಂಧಾನಂ ಕುರ್ವಂತಿ. ದೂರಂ ಗಚ್ಚತು ಬಾಣಃ ಇತಿ ಚೇತ್ ಪೃಷ್ಠತಃ ಆಕರ್ಷಣಂ ಕರಣೀಯಂ. ಕಿಯತ್ಪರ್ಯಂತಂ ಆಕರ್ಷಣಂ ಕೃತವಾನ್ ಇತಿ ಚೇತ್ ದಕ್ಷಿಣನೇತ್ರಪರ್ಯಂತಂ ತಸ್ಯ ಮುಷ್ಟಿಃ ದಕ್ಷಿಣನೇತ್ರಸಮೀಪೆ ಆಗತಾ ಅಸ್ತಿ. ಅತಃ ಸಹ ದಕ್ಷಿಣಾಪಾಂಗನಿವಿಷ್ಟಮುಷ್ಟಿಃ ಅಸ್ತಿ. ಅಪಾಂಗಃ ನೇತ್ರಸ್ಯ ಅಂತಿಮಭಾಗಃ ಕಟಾಕ್ಷಃ ಇತಿ ವದಾಮಃ. ತಾವತ್ಪರ್ಯಂತಂ ಇದಾनीಂ ಅಪಾಂಗಪರ್ಯಂತಂ ಮುಷ್ಟಿಃ ನಿವಿಷ್ಟಃ ಅಸ್ತಿ. ಅಪಾಂಗೇ ಮುಷ್ಟಿಃ ನಿವಿಷ್ಟಃ ಅಸ್ತಿ. ಕಿಮರ್ಥಮಿತಿ ಚೇತ್ ಬಾಣಪ್ರಯೋಗನಿಮಿತ್ತಂ. ಅತಃ ದಕ್ಷಿಣಾಪಾಂಗನಿವಿಷ್ಟಮುಷ್ಟಿಂ ತಥೈವ ನತಾಂಸಂ ತಸ್ಯ ಅಂಶಭಾಗಃ ಯः अस्ति सः नतः जातः अस्ति. इत्युक्ते वक्रीकृतवान् अस्ति. बाणप्रयोगं कर्तुं सः अंशभागं वक्रीकृतवान् अस्ति. नतांसं तथैव आकुञ्चितसव्यपादं वामपादं सः आकुञ्चितं कृतवान् अस्ति, वक्रं कृतवान् अस्ति. एवं साक्षात् स्थित्वा बाणप्रयोगः न क्रियते. वामपादं किञ्चित् आकुञ्चितमस्ति, किञ्चित् वक्रीकृतमस्ति. आकुञ्चितवामपादम् अनन्तरम् आकुञ्चितसव्यपादं, सव्य वाम, सव्यपादं वाकुञ्चितसव्यपादः अस्ति. तथैव चक्रीकृतचारुचापः. सः चापः धनुः इदानीं कथमस्ति इति चेत् चक्रीकृतमस्ति, चक्रवत् कृतमस्ति. इत्युक्ते एकं चक्रमित्युक्ते एकं वृत्तं भवति. तत्र वृत्तस्य अर्धभागे किमस्ति? धनुः अस्ति. पुनः अर्धभागे किमस्ति इति चेत् ज्या अस्ति, रज्जुः अस्ति. अतः मिलित्वा एकं चक्रं भवति. अतः धनुः इदानीं कथमस्ति इति चेत् चक्रीकृतमस्ति. सः चापः चारुः सुन्दरोऽपि अस्ति. अतः चक्रीकृतचारुचापः मन्मथः. सः पुनः प्रहर्तुम् अभ्युद्यतः अस्ति. प्रहर्तुं सन्नद्धः अस्ति. अभ्युद्यतः सन्नद्धः इदानीं प्रयत्नं कुर्वन् अस्ति. कः इति चेत् आत्मयोनिः. आत्मयोनिः मन्मथस्य अन्यत् नाम. आत्मयोनिः. आत्मयोनिं सः ददर्श. मन्मथस्य कानिचित् विशेषणानि सन्ति. कानि इति चेत् प्रथमं दक्षिणापांगनिविष्टमुष्टिः. दक्षिणस्य अपांगः यः अस्ति, अपांगपार्श्वे मुष्टिः तेन निहिता अस्ति, तादृशं दक्षिणापांगनिविष्टमुष्टिं. तथैव नतांसः अस्ति. नतः अंसः येन सह नतांसः. तथैव आकुञ्चितसव्यपादम्. आकुञ्चितः सव्यपादः येन सह आकुञ्चितसव्यपादः, तादृशं. तथैव चक्रीकृतचारुचापं. चक्रीकृतः चारुचापः येन सह चक्रीकृतचारुचापं. तथैव प्रहर्तुम् अभ्युद्यतः, ताडयितुम् उद्युक्तम् आत्मयोनिं मन्मथं सः ददर्श. मन्मथस्य विशेषणानि सर्वाणि एकत्र आनयामः चेत् सः दक्षिणापांगनिविष्टमुष्टिं नतांसम् आकुञ्चितसव्यपादं चक्रीकृतचारुचापं प्रहर्तुम् अभ्युद्यतम् आत्मयोनिं
ददर्श एवम् अन्वयः। ज्ञातो वा अन्वयः ज्ञातो वा? पुनः एकवारं वदामि। सः परमेश्वरः दक्षिणापाङ्गनिविष्टमुष्टिं नतांसम् आकुञ्चितसव्यपादं चक्रीकृतचारुचापं प्रहर्तुम् अभ्युद्यतम् आत्मयोनिं ददर्श। अतः अन्वयः पठामः। नतांसम्, अंसः नाम अयं भागः, अंसः इति कथ्यते। अंसः इदानीं नतः अस्ति, वक्रीकृतः अस्ति। बाणप्रयोगं कर्तुम् एवं कृतवान् किल, वक्रः जातः अस्ति, तदर्थं नतांसम्। परमेश्वरः ददर्श, दृष्टवान्। सः इत्युक्ते परमेश्वरः। कं दृष्टवान्? मन्मथं दृष्टवान्। आत्मयोनिं मन्मथं सः परमेश्वरः ददर्श, दृष्टवान्। सदक्षिणापाङ्गनिविष्टमुष्टिं नतांसमाकुञ्चितसव्यपादम् ददर्श चक्रीकृतचारुचापं प्रहर्तुमभ्युद्यतमात्मयोनिम् तपः परामर्शविवृद्धमन्योः भ्रूभङ्गदुष्प्रेक्ष्य मुखस्य तस्य स्फुरन्नुदर्चिः सहसा तृतीयात् अक्ष्णः कृशानुः किल निष्पपात। ततः तपः परामर्श विवृद्धमन्योः भ्रूभंग दुष्प्रेक्ष्य मुखस्य तस्य स्फुरन्नुदर्चिः सहसा तृतीयात् अक्ष्णः कृशानुः किल निष्पपात। सहसा झटिति एव, विलंबं विना, अनुक्षणम् इत्यर्थः। सहसा एव तस्य अक्ष्णः, परमेश्वरस्य नेत्रात्, अक्ष्णः इति पंचमी विभक्ति अत्र, परमेश्वरस्य नेत्रात् कृशानुः निष्पपात। कृशानुः अग्निः। परमेश्वरस्य नेत्रात्, कस्मात् नेत्रात्? तृतीयात् नेत्रात्। अन्ये ये द्वे नेत्रे सामान्ये स्तः ततः न, तृतीयात् नेत्रात् कृशानुः बहिरागतः। कृशानुः नाम अग्निः। कस्य नेत्रात् इति चेत् शिवस्य। कीदृशस्य शिवस्य इति चेत् तपः परामर्श विवृद्धमन्योः। इदानीं तस्य तपसः परामर्शः जातः। अत्र परामर्शशब्दस्य विघ्नः इत्यर्थः। तपसः मध्ये विघ्नः जातः अस्ति, तस्य कारणं सः इदानीं तस्य मन्युः विवृद्धः अस्ति। मन्युः कोपः। तपसः विघ्नकारणात् तस्य मन्युः इदानीं विवृद्धः अस्ति, तादृशस्य शङ्करस्य। अतः तपः परामर्श विवृद्धमन्योः परमेश्वरस्य। परमेश्वरस्य अन्यदपि विशेषणमस्ति, भ्रूभङ्ग दुष्प्रेक्ष्य मुखस्य। सः कोपेन तथा भ्रूभङ्गं कृतवान् अस्ति। यदा कोपः भवति वयं भ्रूभङ्गं कुर्मः किल, कथमपि कुर्मः भ्रुवम्, एवं भ्रूभङ्गं कृतवान् अस्ति। यथा सः दुष्प्रेक्ष्यः जातः अस्ति, तस्य मुखं द्रष्टुमेव भयं भवति। दुष्प्रेक्ष्यं मुखम् अस्ति। दुःखेन द्रष्टुं योग्यं दुष्प्रेक्ष्यं, सुखेन द्रष्टुं योग्यं सुप्रेक्ष्यं भवति। किन्तु अतीव कोपं करोति चेत् तस्य मुखं किं भवति? दुष्प्रेक्ष्यं भवति। कथं, केन प्रकारेण दुष्प्रेक्ष्यम् इति चेत् भ्रूभङ्गकारणेन। अतः भ्रूभङ्गदुष्प्रेक्ष्यमुखः शङ्करः अस्ति। तादृशस्य शङ्करस्य भ्रूभङ्गदुष्प्रेक्ष्यमुखस्य तपः परामर्श विवृद्धमन्योः तस्य अक्ष्णः सकाशात्। अक्ष्णः नाम नेत्रात्। कस्मात् नेत्रात् इति चेत् तृतीयात् नेत्रात् कृशानुः निष्पपात। कीदृशः कृशानुः इति चेत् स्फुरन्नुदर्चिः।
उदर्चिः ज्वाला, ज्वालाः ततः स्फुरन्ति। सामान्यः बाणः नास्ति, बाणः अस्ति न, बाणः न, दृष्टिः, दृष्ट्याम् इदानीं ज्वालाः निस्सरन्ति। अतः स्फुरन् उदर्चिः, तादृशः कृशानुः शङ्करस्य ललाटे विद्यमानात् तृतीयनेत्रात् इदानीं सः निष्पपात, बहिः अपतत्। तादृश अग्निः शङ्करस्य ललाटात् निःसृतः अभवत्। शङ्करस्य विशेषणं सर्वम् एकत्र आनयामः, स्पष्टं भवति तदा। तपः परामर्शविवृद्धमन्योः भ्रूभङ्गदुष्प्रेक्ष्यमुखस्य तस्य परमेश्वरस्य तृतीयात् अक्ष्णः उदर्चिः कृशानुः। स्फुरन्नुदर्चिः इति तु कृशानुः इत्यस्य विशेषणं। स्फुरन्नुदर्चिः कृशानुः निष्पपात, सहसा निष्पपात। सहसा आवश्यकं चेत् आरम्भे वदतु। सहसा तपः परामर्शविवृद्धमन्योः, अस्तु अनन्तरमेव वदतु। तपः परामर्शविवृद्धमन्योः भ्रूभङ्गदुष्प्रेक्ष्यमुखस्य तस्य परमेश्वरस्य तृतीयात् अक्ष्णः स्फुरन्नुदर्चिः कृशानुः सहसा निष्पपात किल बहिरागतः खलु इति। अन्वयः ज्ञातः? कोऽपि शब्दः ज्ञातः अस्ति वा? पुनः अन्वयः वक्तव्यो वा? तप् परामर्शशब्दस्य अत्र विघ्नः इत्यर्थः। तपसः परामर्शः जातः, तपसः विघ्नः जातः अस्ति किल, तस्मात् कारणात् तस्य मन्युः प्रवृद्धः अभवत्। मन्युः कोपः, यस्य कोपः प्रवृद्धः अस्ति तादृशः परमेश्वरः। विवृद्धः अधिकः जातः, वर्धते, विवृद्धः। विवृद्धमन्युः सः शङ्करः। मन्योः इति षष्ठीविभक्ति, गुरुः गुरोः इति भवति किल, विवृद्धमन्योः परमेश्वरस्य। तपः परामर्शविवृद्धमन्योः भ्रूभङ्गदुष्प्रेक्ष्यमुखस्य तस्य परमेश्वरस्य तृतीयात् अक्ष्णः, तृतीयात् नेत्रात् स्फुरन्नुदर्चिः ज्वालाभिः सहितः, यत्र ज्वालाः स्फुरन्त्यः सन्ति तादृशः कृशानुः अग्निः सहसा निष्पपात, बहिः पतितः अभवत् अग्निः। पठामः तर्हि। ततः कृशानुः अग्निः तपः परामर्शविवृद्धमन्योः भ्रूभङ्गदुष्प्रेक्ष्यमुखस्य तस्य स्फुरन्नुदर्चिः सहसा तृतीयात् अक्ष्णः कृशानुः किल निष्पपात। शङ्करः इदानीं तृतीयं नेत्रम् उद्घाटितवान्। सा तृतीयं नेत्रम् उद्घाटयति चेत् किं भवति? दाहः भविष्यत्येव। तदा देवाः सर्वेपि आकाशे स्थित्वा पश्यन्तः भवन्ति किल, अतः ते सर्वेपि इदानीं भीताः अभवन्। ते किं कृतवन्तः इति चेत् क्रोधं प्रभो संहर संहरेति यावद्गिरः खे मरुतां चलन्ति चरन्ति चरन्ति तावत् सवह्निर्भवनेत्र जन्मा भस्मावशेषं मदनं चकार। क्रोधं प्रभो संहर संहर इति यावत् गिरः खे मरुतां चरन्ति तावत् सः वह्निः भवनेत्र जन्म भस्मावशेषं मदनं चकार। इदानीम् ईश्वरः किमपि करिष्यति इति भीत्या देवाः सर्वेपि तं सान्त्वयितुं तस्य समाधानं कर्तुं प्रार्थनाम् आरब्धवन्तः। किमिति? हे प्रभो क्रोधं संहर, क्रोधं संहर, संहर संहर संहार संहर उपसंहारं करोतु, भवतः क्रोधस्य उपसंहारं करोतु, नियमनं करोतु इति ते सर्वेपि तस्य प्रार्थनां कृतवन्तः। कुत्र इति चेत् खे, खे नाम आकाशे,
ಖೇ ಮರುತಾಂ ಗಿರಃ ಚರಂತಿ. ಅತ್ರ ಮರುತ್ ಶಬ್ದಸ್ಯ ದೇವಾಃ ಇತ್ಯರ್ಥಃ. ಮರುತಾಂ ನಾಮ ದೇವಾನಾಂ ಗಿರಃ ವಚನಾನಿ ಯದಾ ಆಕಾಶೇ ಚರಂತಿ. ದೇವಾಃ ಸರ್ವೇಪಿ ವದಂತಃ ಸಂತಿ ಪ್ರಭೋ ಕ್ರೋಧಂ ಸಂಹರ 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 ಸರ್ವೇ ವದಂತಃ ಸಂತಿ. ತಾನಿ ವಚನಾನಿ ಆಕಾಶೇ ಸರ್ವತ್ರ ವ್ಯಾಪ್ತಾನಿ ಸಂತಿ. ಏವಂ ಯದಾ ದೇವಾಃ ಸರ್ವೇಪಿ ಹೇ ಪ್ರಭೋ ಕ್ರೋಧಂ ಸಂಹರ ಸಂಹರ ಇತಿ ಯಾವತ್ ಉಕ್ತವಂತಃ ತಾವದೇವ ತಸ್ಮಿನ್ನೇವ ಕ್ಷಣೆ ತಾವತಾ ಏವ ಸಹ ವನ್ಹಿಃ ಭವನೇತ್ರ ಜನ್ಮ ವನ್ಹಿಃ ಈಶ್ವರಸ್ಯ ನೇತ್ರಾತ್ ಜಾತಃ ಅಗ್ನಿಃ. ಭವನೇತ್ರ ಜನ್ಮ ಅಗ್ನಿಃ ಕಿಂ ಅಕರೋತಿ ಇತಿ ಚೇತ್ ಭಸ್ಮಾವಶೇಷಂ ಮದನಂ ಚಕಾರ. ಝಟಿತಿ ಫ್ರಾಕ್ಷನ್ ಆಫ್ ಎ ಸೆಕೆಂಡ್ ಇತಿ ವದಾಮ ಕಿಲ ತಾವತಾ ಅಲ್ಪೇನ ಕಾಲೇನ ಸಹ ಮನ್ಮಥಃ ಇದಾनीं ಭಸ್ಮಾವಶೇಷಃ ಜಾತಃ. ಮನ್ಮಥಃ ಪೂರ್ವಂ ಆಸೀತ್ इति वक्तुं तत्र इदानीम् अवशेषः कः अस्ति इति चेत् भस्म केवलम् अस्ति. अतः मदनं भस्मावशेषं चकार. भस्मावशेषं मदनं चकार कृतवान्. कः कृतवान्? शङ्करः कृतवान्. शङ्करः तत्रापि भवनेत्रजन्मा वह्निः. शङ्करस्य ललाटात् उत्पन्नः अग्निः सः मदनं भस्मावशेषं चकार कृतवान्. अन्वयः एवं वक्तव्यः. प्रभो क्रोधं संहर संहर इति यावत् खे मरुतां गिरः चरन्ति. गीः गिरौ गिरः नाम वचनानि तेषाम् उक्तयः यदा आकाशे सञ्चरन्ति खे गिरः यावत् सञ्चरन्ति तावत् सः भवनेत्रजन्मा वह्निः मदनं भस्मावशेषं चकार अकरोत्. ततो अन्वयः प्रभो क्रोधं संहर संहर इति यावत् खे मरुतां गिरः सञ्चरन्ति तावत् सः भवनेत्रजन्मा वह्निः मदनं भस्मावशेषं चकार. क्रोधं प्रभो संहर संहरेति यावत् गिरः खे मरुतां चरन्ति तावत् स वह्निर्भवनेत्रजन्मा भस्मावशेषं मदनं चकार. मन्मथस्य अंगानि सर्वाणि तत्र नष्टानि अभवन्. अत एव सः अनङ्गः अभवत्. वर्षद्वयात् पूर्वं गते चक्रे रघुवंशस्य पाठनं कृतमासीत्. ततोपि पूर्वतने वर्षे चम्पूरामायणं पाठितमासीत्. तदा एषः प्रसङ्गः आगतः आसीत्. विश्वामित्रः रामलक्ष्मणौ एकत्र नयति. तत्वा तत्र मार्गे अङ्गदेशस्य प्रसङ्गः भवति. किमर्थम् अङ्गदेशः इति नाम आगतम् इति चेत् अत्रैव मन्मथस्य अङ्गानि सर्वाणि नष्टानि अभवन्, अनङ्गः अभवत्. तदर्थम् अङ्गदेशः इति अस्य नाम आगतम् इत्यादि कथा चम्पूरामायणे अस्ति. अतः इदानीं शङ्करः तस्य नेत्रस्य ज्वालया मन्मथं भस्मावशेषं चकार. अग्रे तमाशु विघ्नं तपसस्तपस्वी वनस्पतिं वज्र इवावभज्य स्त्रीसन्निकर्षं परिहर्तुमिच्छन् अन्तर्दधे भूतपतिः स भूतः. तम् आशु विघ्नं तपसः तपस्वी वनस्पतिं वज्रः इव अवभज्य स्त्रीसन्निकर्षं परिहर्तुम् इच्छन् अन्तर्दधे भूतपतिः स भूतः. शङ्करः ज्ञातवान् किमिति चेत् तपसः विघ्नः एषः. विघ्नः नाम विघ्नकारकः कः इति चेत् मन्मथः अस्ति. अतः
ತಪಃ ಕಾರಕಂ ತಪಸಃ ವಿಘ್ನಕಾರಕಂ ಏತಂ ಮನ್ಮಥಂ ತಮೇವ ವಿಘ್ನಂ ಸಹ ಅವಭಜ್ಯ ನಾಶಯಿತ್ವ ತಪಸಃ ವಿಘ್ನರೂಪೇಣ ಉಪಸ್ಥಿತಂ ಮನ್ಮಥಂ ಅವಭಜ್ಯ ತಸ್ಯ ಭಂಜನಂ ಕೃತ್ವ ನಾಶಯಿತ್ವ ಭಸ್ಮಸಾತ್ ಕೃತ್ವ ಕಥಮಿವ ಇತಿ ಚೇತ್ ವನಸ್ಪತಿಂ ವಜ್ರಃ ಇವ ವಜ್ರಃ ನಾಮ ವಜ್ರಾಯುಧಂ ವಜ್ರಾಯುಧಂ ಕಿಂ ಕರೋತಿ ಇತಿ ಚೇತ್ ವನಸ್ಪತಿಂ ನಾಮ ಪರ್ವತಂ ವಜ್ರಾಯುಧಃ ಭಂಜಯತಿ ಕಿಲ ವಜ್ರಪಾಣಿಃ ಸಹ ಕಥಾಯಾಮಸ್ತಿ पूर्वं कदाचित् सः वज्रेण पर्वतानां पक्षच्छेदनं कृतवान् पर्वतभञ्जनं करोति इति कथा अस्ति अतः यथा वज्रः वनस्पतिं भञ्जयति तद्वत् वज्रः वनस्पतिम् इव तपसः विघ्नम् अवभज्य तपसः विघ्नं यानी मन्मथः एव तपसः विघ्नः अतः तपसः विघ्नः यः उपस्थितः तं विघ्नम् अवभज्य भञ्जयित्वा आशु झटिति एव सः तदनन्तरम् आशु शीघ्रं झटिति एव सः तपस्वी परमेश्वरः स्त्रीसन्निकर्षं परिहर्तुमिच्छन् इतः परं स्त्रियः सन्निकर्षः न भवेदेव सम्पर्कः मा भवतु एव तस्य परिहारः करणीयः इति चिन्तयित्वा स्त्रीसन्निकर्षं परिहर्तुमिच्छन् तत्क्षणादेव अंतर्दधे सः अंतर्हितः अभवत् अदृश्यः जातः कैः सह इति चेत् सभूतः तेन सह भूताः सन्ति किल भूतगणाः सर्वे भवन्ति अतः सभूतः सः भूतपतिः सः परमेश्वरः अंतर्दधे अंतर्हितः अभवत् सः अन्यत्र अदृश्यः जातः अतः तं तपसः विघ्नं तपस्वी शंकरः आशु वज्रः वनस्पतिम् इव अवभज्य कथमिव अवभज्य वज्रः वनस्पतिमिव अवभज्य स्त्रीसन्निकर्षं परिहर्तुम् इच्छन् सः भूतपतिः सभूतः अंतर्दधे अंतर्हितः अभूत् पुनः वदामि तम अथवा तपसः तं विघ्नं तपसः विघ्नरूपेण उपस्थितं तं प्रसंगं तम आशु अवभज्य कथमिव इति चेत् वज्रः वनस्पतिमिव अवभज्य वज्रः यथा अवस्पतिं किं वनस्पतिं भञ्जयति तद्वत् अवभज्य स्त्रीसन्निकर्षं परिहर्तुम् इच्छन् भूतपतिः सनाथः सन् सभूतः सन् सः अंतर्दधे अंतर्हितः अभूत् ज्ञाताः सर्वे शब्दाः सभूतः भूतगणैः सह शंकरः यत्र अस्ति तत्र भूतगणाः भवन्ति किल नंदी भृंगी ऋचस्तुंडी इत्यादि तत्र बहवः शब्दाः सन्ति ते सर्वेपि तस्य भूतगणाः भवन्ति तम आशु आशु नाम झटिति शीघ्रम् अव्ययम् आशु इति एकम् अव्ययम् शंकरः शीघ्रं तोषं प्राप्नोति अतः तस्य एकं नाम अस्ति आशुतोषः किञ्चित् स्तोत्रं कुर्वन्ति चेत् झटिति शंकरस्य सन्तोषः भवति अतः सः आशुतोषः आशु तुष्यति इति आशुतोषः सो आशु शब्दस्य शीघ्रम् इत्यर्थः अतः अव्ययं तत् तम आशु तं तपसः विघ्नम् आशु अवभज्य कथमिव इति चेत् वज्रः वनस्पतिमिव अवभज्य स्त्रीसन्निकर्षं परिहर्तुम् इच्छन् भूतपतिः सभूतः सन् अंतर्दधे सर्वे शब्दाः ज्ञाताः इदानीं तमाशु विघ्नं तपसस्तपस्वी वनस्पतिं वज्र इवावभज्य स्त्रीसन्निकर्षं परिहर्तुमिच्छन् अंतर्दधे भूतपतिः स भूतः
ಶೈಲಾತ್ಮಜಾಪಿ ಪಿತುರುಚ್ಛಿರಸೋಭಿಲಾಷಂ ವ್ಯರ್ಥಂ ಸಮರ್ಥ್ಯ ಲಲಿತಂ ವಪುರಾತ್ಮನಶ್ಚ ಸಖ್ಯೋ ಸಮಕ್ಷಮಿತಿ ಚಾಧಿಕ ಜಾತ ಲಜ್ಜಾ ಶೂನ್ಯಾ ಜಗಾಮ ಭವನಾಭಿಮುಖೀ ಕಥಂಚಿತ್. ಶೈಲಾತ್ಮಜಾ ಅಪಿ ಪಿತುಃ ಉಚ್ಛಿರಸಃ ಅಭಿಲಾಷಂ ವ್ಯರ್ಥಂ ಸಮರ್ಥ್ಯ ಲಲಿತಂ ವಪುಃ ಆತ್ಮನಃ ಚ ಸಖ್ಯೋಃ ಸಮಕ್ಷಂ ಇತಿ ಚ ಅಧಿಕಜಾತಲಜ್ಜಾ ಶೂನ್ಯಾ ಜಗಾಮ ಭವನಾಭಿಮುಖಿ ಕಥಂಚಿತ್. ಸೊ ಪುರತಃ ವಿದ್ಯಮಾನಸ್ಯ ಮನ್ಮಥಸ್ಯ ದಹನಮಭವತ್. ತದನಂತರಂ ಪರಮೇಶ್ವರಃ ಕ್ಷಣಮಪಿ ತತ್ರ ನ ಸ್ಥಿತವಾನೇವ, ಅನುಕ್ಷಣಂ ಸಹ ಅಂತರ್ದಧೆ, ಭೂತೈಃ ಸಹಿತಃ ಗತವಾನೇವ. ಏತತ್ ಸರ್ವಂ ಯದಾ ದೃಷ್ಟವತಿ ತದಾ ಪಾರ್ವತಿ ಚಿಂತಿತವತಿ, ಉಚ್ಛಿರಸಃ ಪಿತುಃ ಅಭಿಲಾಷಂ ವ್ಯರ್ಥಂ ಸಮರ್ಥ್ಯ. ಮಮ ಪಿತುಃ ಕಶ್ಚನ ಅಭಿಲಾಷಃ ಆಸೀತ್, ಅಭಿಲಾಷಃ ಇಚ್ಛಾ ಆಸೀತ್. किमिति इच्छा आसीत् मम पितुः? मम पुत्री शङ्कराय दातव्या इति तस्य इच्छा आसीत्. किन्तु इदानीं मम पितुः अभिलाषः व्यर्थः जातः. उच्छिरसः नाम उन्नतं शिरः यस्य सः उच्छिराः नाम श्रेष्ठः इत्यस्य. उन्नतस्य स्वस्य पितुः अभिलाषं व्यर्थं समर्थ्य, एष अभिलाषः व्यर्थः इति समर्थनं कृत्वा विचिन्त्य इत्यर्थः. अतः मम पितुः हिमालयस्य अभिलाषः व्यर्थः इति एकः अंशः. द्वितीयः अंशः अस्ति आत्मनः ललितं वपुः अपि व्यर्थं चिन्तयित्वा. एतावत्पर्यन्तं पार्वत्याः मनसि स्वस्य शरीरम् अत्यन्तं सुन्दरं सा कदापि न उक्तवती, किन्तु कालिदासः बहुभिः श्लोकैः पार्वत्याः सौन्दर्यं वर्णितवान् अस्ति पूर्वम्. अतः तस्याः मनसि कदाचित् मम शरीरम् अत्यन्तं ललितं सुन्दरम् इति कदाचित् कश्चन अहङ्कारभावः आसीत् इति मन्ये. किन्तु इदानीम् आत्मनः ललितं वपुः अपि व्यर्थम् इति चिन्तयित्वा विषयद्वयं सा व्यर्थमिति चिन्तयति. किमिति चेत् प्रथमम् उच्छिरसः पितुः अभिलाषं व्यर्थं समर्थ्य, तथैव आत्मनः ललितं वपुः अपि व्यर्थं समर्थ्य. तदनन्तरं सख्योः समक्षं जातलज्जा अधिकजातलज्जा, तत्रापि सख्योः पुरतः एवं प्रवृत्तमिति कारणतः तस्याः अत्यन्तम् अधिका लज्जा जाता अस्ति. सख्योः समक्षम् अधिकजातलज्जा भूत्वा सः शून्या भूत्वा शून्यमनसा सा इदानीं भवनाभिमुखी सति कथञ्चित् जगाम. इतः परम् अत्र स्थित्वा तपसा आचरणेन किं प्रयोजनं? यस्य परिचर्या करणीया इति आगतवती अस्ति सः परमेश्वरः एव इतः गतवान् अस्ति. तस्य परिचर्यां कर्तुम् आगतवती अस्ति, स एव इतः गतवान् अस्ति. गमनसमये सः विषयद्वयं कल्पितवान् अस्ति. किमिति चेत् भवत्याः पितुः अभिलाषः यः अस्ति सः व्यर्थः इति बोधितवान् अस्ति. अन्योपि अंशः कः इति चेत् ललितं शरीरं यदस्ति तदपि व्यर्थम् इति सः बोधितवान् अस्ति. तद् ज्ञात्वा सा समर्थ्य नाम विचिन्त्य इत्यर्थः. एवं चिन्तनं कृत्वा सा सख्योः पुरतः एव जातलज्जा भूत्वा लज्जाम् अनुभूय सा स्वगृहाभिमुखी भूत्वा कथञ्चित् शून्या सा, शून्या नाम शून्यमनसा सा कथमपि स्वगृहाभिमुखी जगाम गतवती. अन्वयः शैलात्मजा अपि पर्वतस्य पुत्री शैलात्मजा पार्वती अपि उच्छिरसः पितुः अभिलाषम् उन्नतस्य अथवा श्रेष्ठस्य पितुः हिमालयस्य अभिलाषम् इच्छां तथैव आत्मनः ललितं वपुः अपि व्यर्थं समर्थ्य.
व्यर्थं समर्थ्य इत्यस्ति किल, एतत् शब्दद्वयं द्वयोरपि अन्वितं भवति. किमिति चेत् उच्छिरसः पितुः अभिलाषम् इत्यस्यापि आत्मनः ललितं वपुः इत्यस्यापि व्यर्थं समर्थ्य सख्योः समक्षम् अधिकजातलज्जा भूत्वा सा शून्या सती भवनाभिमुखी कथञ्चित् जगाम. अत्यन्तं दुःखेन, शून्या नाम शून्यमनस्का सती, मनसि सर्वमपि शून्यं प्रवृत्तमस्ति, तादृशा भावना भवति किल, तादृशी भावना तथा भूत्वा शून्या सती सा स्वगृहाभिमुखी भवनाभिमुखी स्वगृहाभिमुखी भूत्वा सा कथञ्चित् तथा जगाम. गतवती. प्रश्नः. उच्छिरसः नाम उन्नतशिरस्कः नाम श्रेष्ठः इति तात्पर्यः. हिमालयः कीदृशः इति चेत् उन्नतशिरः, उन्नतशिराः हिमालयः, उच्छिराः हिमालयः. तस्य हिमालयस्य अभिलाषं व्यर्थं मत्वा स्वस्य ललितं वपुः अस्ति तदपि व्यर्थम् इति मत्वा सा तदनन्तरम् अधिकजातलज्जा भूत्वा स्वगृहाभिमुखं प्रति सा कथञ्चित् जगाम. कथमपि गतवती. शैलात्मजापि पितुरुच्छिरसोऽभिलाषम् व्यर्थं समर्थ्य ललितं वपुरात्मनश्च सख्यो समक्षमिति चाधिकजातलज्जा शून्या जगाम भवनाभिमुखी कथञ्चित्. अत्र एषः सर्गः समाप्तः भवति. अग्रिमः सर्गः वस्तुतः चतुर्थसर्गः यः अस्ति, चतुर्थसर्गे मन्मथः दग्धः इति दृष्ट्वा रतिः विलापं करोति. अतः चतुर्थसर्गः पूर्णतः रतिविलापः अस्ति. अतः सः सर्गः अत्र परिहृतः अस्ति. पञ्चमसर्गात् केचन श्लोकाः स्वीकृताः सन्ति. 10 निमेषानन्तरं पुनः मिलामः. 10 निमेषानन्तरं पुनः आरम्भं कुर्मः. 10:07 समापयामः. अतः केवलं 40 निमेषाः लभ्यन्ते. शीघ्रम् आगच्छन्तु. आरम्भं कुर्मः किल. पञ्चमः सर्गः इतः परं भवेत्, आरब्धव्यः अस्ति. पञ्चमे सर्गे विशेषतया आरम्भे तु पार्वती तपः आचरितुं गच्छति, तपसः आरम्भं करोति. तस्याः तपसः वर्णनं सर्वमस्ति. अनन्तरं ब्रह्मचारिरूपेण शिवः तत्र आगच्छति. तयोः सम्भाषणम् इत्यादिकं तस्मिन् सर्गे अस्ति, पञ्चमे सर्गे. किन्तु अतीव रुचिकरः भागः अस्ति एषः कुमारसम्भवस्य. अतीव आसक्तिपूर्णः अस्ति. वयं ज्ञातुं शक्नुमः, अनुभवामः, पश्यामः. पञ्चमः सर्गः. तथा समक्षं दहता मनोभवम् पिनाकिना भग्नमनोरथा सती निनिन्दरूपं हृदयेन पार्वती प्रियेषु सौभाग्यफला हि चारुता. तथा समक्षं दहता मनोभवं पिनाकिना भग्नमनोरथा सती निनिन्द रूपं हृदयेन पार्वती प्रियेषु सौभाग्यफला हि चारुता. तथा तेन प्रकारेण समक्षं मनोभवं दग्धवान्. समक्षम् अक्ष्णोः पुरतः एव पार्वती पश्यन्ती एव आसीत्. शङ्करं पश्यन्ती आसीत्. तावति काले शङ्करः नेत्रे उद्घाटितवान्. मन्मथस्य दहनं जातं. समक्षमेव एतद् प्रवृत्तं. तथा समक्षं मनोभवं दहता पिनाकिना तेन सा पार्वती भग्नमनोरथा जाता. तस्याः मनोरथः आसीत् किल,
ಶಿವಃ ಪ್ರಾಪ್ತವ್ಯಃ ಇತಿ ಸಾ ಭಗ್ನಮನೋರಥಾ ಜಾತಾ ಅಸ್ತಿ. ಭಗ್ನಮನೋರಥಾ ಜಾತಾ ಸಾ ಸತಿ ನಿನಿಂದರೂಪಂ ಹೃದಯೇನ ಪಾರ್ವತಿ. ಸಾ ಸ್ವಸ್ಯ ರೂಪಂ ಯದಾಸೀತ್ ಯಸ್ಯ ವಿಷಯೇ ತಸ್ಯಾಹ ಮನಸಿ ಕಶ್ಚನ ಗರ್ವಃ ಪ್ರಾಯಃ ಸ್ಯಾತ್ ತದ್ ರೂಪಂ ಸಾ ಇದಾನೀಂ ಹೃದಯೇನ ನಿನಿಂದ. ಮನಸಾ ಸಾ ಸ್ವಸ್ಯ ರೂಪಸ್ಯ ನಿಂದನಂ ಕೃತವತಿ ಅಸ್ತಿ. ಹೃದಯೇನ ಸಾ ಸ್ವಸ್ಯ ರೂಪಂ ನಿನಿಂದ ನಿಂದಿತವತಿ. ಕಿಮರ್ಥಮಿತಿ ಚೇತ್ ಪ್ರಿಯೇಷು ಸೌಭಾಗ್ಯಫಲಾ ಹಿ ಚಾರುತಾ. ಚಾರುತಾ ನಾಮ ಕಾ? ಚಾರುತಾ ನಾಮ ಚಾರುತ್ವಂ. ಸೌಂದರ್ಯಂ ನಾಮ ಕಿಮಿತಿ ಚೇತ್ ಸೌಭಾಗ್ಯಫಲಾ ಭವೇತ್ ಪ್ರಿಯೇಷು. ಸಾ ಪ್ರಿಯೇಷು ಸೌಭಾಗ್ಯಫಲಾ ಭವತಿ ಚೇತ್ ತದಾನೀಮೇವ ತಸ್ಯ ಸೌಂದರ್ಯಂ ಇತಿ ನಾಮ. ಅಸ್ಯ ವ್ಯಾಖ್ಯಾನಂ ಲಿಖತಿ ಸೌಂದರ್ಯಸ್ಯ ತದೇವ ಫಲಂ ಯತ್ ಭರ್ತೃಸೌಭಾಗ್ಯಂ ಲಭ್ಯತೆ. ಭರ್ತುಃ ಸೌಭಾಗ್ಯಂ ಪ್ರಾಪ್ನುಯಾತ್ ತರ್ಹಿ ಏವ ಸೌಂದರ್ಯಸ್ಯ ಸಾರ್ಥಕ್ಯಮಸ್ತಿ. ನೋ ಚೇತ್ ತದ್ವಿಫಲಂ ಭವತಿ ಇತಿ ಭಾವಃ. ಇದಾನೀಂ ಭರ್ತಾ ಯಃ ಭವೇತ್ ಇತಿ ತಸ್ಯಾಹ ಮನಸಿ ಇಚ್ಛಾ ಆಸೀತ್ ಕಿಲ, ಸಹ ಯದಿ ದೃಷ್ಟವಾನ್ ಸ್ಯಾತ್ ತರ್ಹಿ ಸೌಂದರ್ಯಂ ಸಾರ್ಥಕಂ ಅಭವಿಷ್ಯತ್. ಇದಾನೀಂ ತದ್ ನ ಭವತಿ ಇತಿ ಕಾರಣತಃ ಸೌಂದರ್ಯಂ ವ್ಯರ್ಥಂ ಇತಿ ತಸ್ಯಾಹ ಭಾವಃ. ಅತಃ ಸೌಂದರ್ಯಂ ತದಾ ಏವ ಫಲಂ ಯದ್ ಭರ್ತೃಸೌಭಾಗ್ಯಂ ಲಭ್ಯತೆ. ಭರ್ತೃರೂಪ ಸೌಭಾಗ್ಯಂ ತು ಅನಯಾ ಇದಾನೀಂ ನ ಪ್ರಾಪ್ತಮಸ್ತಿ. ಅತಃ ಮಮ ರೂಪಮಿದಸ್ತಿ ತದಿದಾನೀಂ ವ್ಯರ್ಥಂ ಇತಿ ಸಾ ಆತ್ಮನಃ ಸೌಂದರ್ಯಂ ಚಾರುತಾಂಚ ಸಾ ಮನಸಾ ಏವ ನಿನಿಂದ. ವಾಕ್ಯದ್ವಯಮಸ್ತಿ ಅತ್ರ. ತಥಾ ಸಮಕ್ಷಂ ದಹತಾ ಪಿನಾಕಿನ ಭಗ್ನಮನೋರಥಾ ಸತಿ ಸಾ ಪಾರ್ವತಿ ಹೃದಯೇನ ರೂಪಂ ನಿನಿಂದ. ದ್ವಿತೀಯಂ ವಾಕ್ಯಮಸ್ತಿ ಪ್ರಿಯೇಷು ಸೌಭಾಗ್ಯಫಲಾ ಹಿ ಚಾರುತಾ. ಚಾರುತಾ ತು ಪ್ರಿಯೇಷು ಸೌಭಾಗ್ಯಫಲಾ ಏವ ಭವತಿ. ಚಾರುತಾ ಸೌಂದರ್ಯಂ ಇತಿ ಯದಸ್ತಿ ತದ್ ತದಾ ಏವ ಸಾರ್ಥಕಂ ಭವತಿ. ಪ್ರಿಯೇಷು ಸೌಭಾಗ್ಯರೂಪೇಣ ತದ್ ಪರಿಣಾಮಂ ಪ್ರಾಪ್ನೋತಿ ತದಾ ಏವ ತದ್ ಸಾರ್ಥಕಂ. ಅನ್ಯಥಾ ಸಾರ್ಥಕಂ ನಾಸ್ತಿ ಇತಿ ತಾತ್ಪರ್ಯ. ಪಠಾಮಃ ಶ್ಲೋಕಂ. ಅನ್ವಯಃ ವಕ್ತವ್ಯಃ ಚೇತ್ ವಾಕ್ಯದ್ವಯಮಸ್ತಿ. ತಥಾ ಸಮಕ್ಷಂ ಮನೋಭವಂ ದಹತಾ ಪಿನಾಕಿನ ಭಗ್ನಮನೋರಥಾ ಸತಿ ಪಾರ್ವತಿ ಹೃದಯೇನ ರೂಪಂ ನಿನಿಂದ. ಹೃದಯೇನ ನಾಮ ಮನಸಾ ಇತ್ಯರ್ಥಃ. ಮನಸಾ ಸಾ ಸ್ವಸ್ಯ ರೂಪಂ ನಿನಿಂದ ನಿಂದಿತವತಿ. ಅನಂತರಂ ಚಾರುತಾ ಪ್ರಿಯೇಷು ಸೌಭಾಗ್ಯಫಲಾ ಹಿ ಏವಂ ಖಲು ಇತ್ಯನ್ವಯ. ತಥಾ ಸಮಕ್ಷಂ ದಹತಾ ಮನೋಭವಂ. ಮನೋಭವಃ ಮನ್ಮಥಃ ಪಿನಾಕಿನ ಭಗ್ನಮನೋರಥಾ ಸತಿ ನಿನಿಂದರೂಪಂ ಹೃದಯೇನ ಪಾರ್ವತಿ ಪ್ರಿಯೇಷು ಸೌಭಾಗ್ಯಫಲಾ ಹಿ ಚಾರುತಾ. ಪಿನಾಕಿ ನಾಮ ಶಂಕರಃ. ಕಿಮರ್ಥಂ ಪಿನಾಕಿ ಇತಿ ನಾಮ? ತಸ್ಯ ಧನುಷಃ ನಾಮ ಪಿನಾಕಃ ಇತಿ. ಸಮೀಚೀನಂ. ಅಗ್ರೆ ಯೇಷ ಸಾ ಕರ್ತುಮವಂಧ್ಯರೂಪತಾಂ ಸಮಾಧಿಮಾಸ್ಥಾಯ ತಪೋಭಿರಾತ್ಮನಃ ಅವಾಪ್ಯತೆ ವಾ ಕಥಮನ್ಯಥಾ ದ್ವಯಂ ತಥಾವಿಧಂ ಪ್ರೇಮ ಪತಿಶ್ಚ ತಾದೃಶಃ. ಈಯೇಷ ಸಾ ಕರ್ತುಂ ಅವಂಧ್ಯರೂಪತಾಂ ಸಮಾಧಿಂ ಆಸ್ಥಾಯ ತಪೋಭಿಃ ಆತ್ಮನಃ ಅವಾಪ್ಯತೆ ವಾ ಕಥಂ ಅನ್ಯಥಾ ದ್ವಯಂ ತಥಾವಿಧಂ ಪ್ರೇಮ ಪತಿಃ ಚ ತಾದೃಶಃ.
अत्रापि वाक्यद्वयमस्ति. पार्वती अनन्तरम् इदानीं निर्णयं कृतवती, निन्दितवती किल, स्वकीयं रूपं सर्वमपि व्यर्थम् इति सा निन्दनं कृतवती. तथापि इदानीं मया शङ्करः प्राप्तव्यः चेत् अनेन सौन्दर्येण तस्य प्राप्तिः सर्वथा न शक्यते. अतः सा तपोभिः समाधिम् आस्थाय, बहुविधैः तपोभिः समाधिं प्राप्य, समाधिः चित्तसमाधिः तादृशं स्थितिं प्राप्य स्वस्य अवन्ध्यरूपता सम्पादनीया. तस्य रूपस्य अवन्ध्यत्वं सफलत्वं, स्वस्य रूपस्य सफलत्वं प्राप्तव्यं चेत् कथमिति चेत् तपोभिः एव. अतः तपोभिः समाधिम् आस्थाय स्वस्य अवन्ध्यरूपताम्, आत्मनः अवन्ध्यरूपतां सा ईयेष, इष्टवती, अपेक्षितवती. सा पार्वती अपेक्षितवती. अन्वयः सा पार्वती तपोभिः समाधिम् आस्थाय आत्मनः अवन्ध्यरूपताम् ईयेष. द्वितीयं वाक्यमस्ति अन्यथा एवं न क्रियेत चेत्, अन्यथा कथम् एतद्द्वयम् अवाप्यते, एतद्द्वयं कथं वा प्राप्तुं शक्यते. किमिति चेत् एकं तु तथाविधं प्रेम पतिश्च तादृशः. पार्वती परमेश्वरयोः प्रेम इत्येतत् असदृशम्. इदा पूर्वं प्रातः उक्तमासीत्, अर्धनारीश्वरः अस्ति सः. स्वस्य शरीरस्य अर्धभागमेव पत्न्यै दत्तवान् अस्ति. अर्धनारीश्वर प्रातः आगतः किल, शरीरार्धहरा इति पार्वत्याः विषये प्रयोगः अस्ति. अतः तादृशं प्रेम सर्वदा सम्पृक्तौ भवतः, वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये इत्यस्ति किल. तादृशं प्रेम यदस्ति तादृशं प्रेम तथैव तादृशः पतिः वा कथं वा प्राप्यते. तत् केवलं शरीरसौन्दर्येण एतेन सर्वेण सर्वथापि प्राप्तुं न शक्यते, केवलं तपसा एव प्राप्तुं शक्यते. अतः तपोभिः समाधिम् आस्थाय स्वस्य किं रूपस्य अवन्ध्यत्वं सफलत्वं प्राप्तुं सा ईयेष, इष्टवती. इष्टवती ईयेष, इच्छति अस्ति किल लिट्लकारे, ईयेष इष्टवती अपेक्षितवती. अन्यथा एतद्द्वयं कथं वा अवाप्यते. तद्वयं किमिति चेत् एकं तु तथाविधं प्रेम, तादृशं प्रेम इत्येकं. द्वितीयं तादृशः पतिः, शङ्करसदृशः पतिः. तथैव उमाशङ्करयोः यत् प्रेम अस्ति तादृशं प्रेम कथं वा प्राप्तुं शक्यते. तादृशं प्रेम तादृशः पतिः वा अन्यथा कथं वा अवाप्यते. केवलं तपसा अवाप्यते इत्यर्थः. अतः सा तपोभिः समाधिम् आस्थाय आत्मनः अवन्ध्यरूपताम् ईयेष, इष्टवती सा. अन्यथा कथं वा द्वयम् अवाप्यते. द्वयं नाम किमिति चेत् एकं तथाविधं प्रेम, तादृशः पतिः च, एतद्द्वयं कथम् अवाप्यते. सरलमस्ति. ईयेष सा कर्तुमवन्ध्यरूपताम् समाधिमास्थाय तपोभिरात्मनः अवाप्यते वा कथमन्यथा द्वयम् तथाविधं प्रेम पतिश्च तादृशः. निशम्य चैनां तपसे कृतोद्यमाम् सुतां गिरीश प्रतिसक्तमानसाम् वाचमेना परिरभ्य वक्षसा निवारयन्ती महतो मुनिव्रतात्. निशम्य च एनां तपसे कृतोद्यमां सुतां गिरीश प्रतिसक्तमानसां.
ಉವಾಚ ಮೇನಾ ಪರಿರಭ್ಯ ವಕ್ಷಸಾ ನಿವಾರಯಂತಿ ಮಹತಃ ಮುನಿವ್ರತಾತ್. ಏತಾಂ ವಾರ್ತಾಂ ಉಮಾಯಾಃ ಮಾತಾ ಸಾ ಮೇನಾ ಶ್ರುತವತಿ ಅಸ್ತಿ. ನಿಶಮ್ಯ ಚ ಏನಾಂ ಏನಾಂ ಶ್ರುತ್ವ कीदृशीम् एनाम् इति चेत् तपसे कृतोद्यम. सा तपः करोमि इति निश्चयं कृतवती किल, तपोभिः एव समाधिमास्थाय इत्युक्तमस्ति. अतः तपसि सा कृतोद्यम. तपसे तपः आचरितुं सा कृतोद्यमा अस्ति, उद्युक्ता अस्ति, सज्जा अस्ति. इदानीं कृतोद्यमां सुतां किमर्थमिति चेत् इदानीं गिरीशप्रतिसक्तमानसा. गिरीशस्य विषये शङ्करस्य विषये तस्य मनः इदानीं गतमस्ति. गिरीशप्रतिसक्ता, प्रतिसक्ता आसक्ता, आसक्तमानसां पुत्रीं निशम्य. पूर्वं गिरिशः इति शब्दः आगतः आसीत्, इदानीं गिरीशः इति शब्दः अस्ति. गिरीशो गिरिशो मृडः इति अमरकोशे अस्ति. अतः गिरीशोऽपि सः एव, गिरिशोऽपि सः एव. अतः गिरीशप्रतिसक्तमानसां पुत्रीं सुतां निशम्य. सा मेना माता अस्ति किल, सा वक्षसा परिरभ्य, वक्षसा तस्याः आलिङ्गनं कृत्वा, परिरभ्य आलिङ्ग्य, वक्षसा तां परिरभ्य महतः मुनिव्रतात् निवारयन्ती उवाच. सा इदानीं महत् मुनिव्रतं कर्तुम् उद्युक्ता अस्ति, तस्मात् निवारयन्ति. महतः मुनिव्रतात् तां निवारयन्ति. सा मेना इदानीं पुत्रीं पार्वतीम् उवाच, उक्तवती. अतः एव तस्याः उमा इति नाम, तपसः निषेधं कृतवती इति प्रातः वयं ज्ञातवन्तः. इदानीं येनां तपसे कृतोद्यमां गिरीशप्रतिसक्तमानसां येनां सुतां निशम्य. एतादृशीं पुत्रीं श्रुत्वा, निशम्य श्रुत्वा, निशम्य श्रुत्वा मेना वक्षसा परिरभ्य तां वक्षसा आलिङ्ग्य महतः मुनिव्रतात् निवारयन्ती एवम् उवाच. निवारयन्ती उवाच. निवारयन्ति, निवारणं कुर्वती, मा गच्छतु मा गच्छतु इति वदन्ति. भवती किमर्थं तत्र गच्छति, तपः किमर्थम् आचरति, अतः तपसः सकाशात् निवारयन्ति, तपः न करोतु इति निवारयन्ति. सा एवम् उवाच. किम् उक्तवती, अग्रे वाक्यमस्ति. सा इदानीम् एवम् उक्तवती, तपसः निवारयन्ती एवम् उवाच. अतः शब्दाः निशम्य चैनां तपसे कृतोद्यमां सुतां गिरीशप्रतिसक्तमानसाम् उवाच मेना परिरभ्य वक्षसा निवारयन्ती महतो मुनिव्रतात्. अग्रिमश्लोके एकस्मिन् पुस्तके एवमेव अस्ति, किन्तु मम समीपे इदानीं विद्यमाने पुस्तके किञ्चित् पाठान्तरमस्ति, तदेव शुद्धम् इति भासते. मनीषिताचार्यगृहेषु देवताः इत्यस्ति किल, तत्र मनीषिताः सन्ति गृहेषु देवताः इति क्रियताम्. मनीषिताः सन्ति गृहेषु देवताः. मलिनाथव्याख्यानसहितं पुस्तकं यदस्ति अत्र एतदेव रूपमस्ति. अतः मनीषिताः सन्ति गृहेषु देवताः तपः क्व वत्से क्व च तावकं वपुः पदं सहेत भ्रमरस्य पेलवम् शिरीषपुष्पं न पुनः पतत्रिणः. मनीषिताः सन्ति गृहेषु देवताः तपः क्व
ವತ್ಸೆ ಕ್ವ ಚ ತಾವಕಂ ವಪುಃ ಪದಂ ಸಹೇತ ಭ್ರಮರಸ್ಯ ಪೇಲವಂ ಶಿರೀಷಪುಷ್ಪಂ ನ ಪುನಃ ಪತತ್ರಿಣಃ. ಸ ಪಾರ್ವತಿ ಇದಾनीं ತಪಃ ಆಚರಾಮಿ ಇತಿ ಪ್ರಸ್ಥಿತವತಿ ಅಸ್ತಿ. ಕಮ್ ಉದ್ದಿಶ್ಯ ತಪಃ ಆಚರತಿ ಇತಿ ಚೇತ್ ದೇವಮುದ್ದಿಶ್ಯ ಖಲು. ಮಾತಾ ವದಂತಿ ಅಸ್ತಿ ಅಸ್ಮಾಕಂ ಗೃಹೇ ಎವ ದೇವಾಃ ಸಂತಿ. ಹಿಮಾಲಯಃ ನಾಮ ದೇವಭೂಮಿಃ, ದೇವಾಃ ಸರ್ವೇಪಿ ತತ್ರೈವ ನಿವಸಂತಿ. ಅತಃ ವದತಿ ಸಾ ಮನೀಷಿತಾಃ ಸಂತಿ ಗೃಹೇಷು ದೇವತಾಃ. ಮನೀಷಿತಾಃ ಅಪೇಕ್ಷಿತಾಃ ಇಷ್ಟಾಃ ದೇವಾಃ ಸರ್ವೇಪಿ ಗೃಹೇ ಎವ ಸಂತಿ. ಮನೀಷಿತಾಃ ಸಂತಿ ಗೃಹೇಷು ದೇವತಾಃ. ಅತಃ ತಾದೃಶಾನಾಂ ದೇವಾನಾಂ ಪ್ರಸಾದಂ ಪ್ರಾಪ್ತುಂ ಪುನಃ ತತ್ರ ಗತ್ವಾ ತಪಃ ಆಚರಾಮಿ ಇತಿ ವದತಿ ಕಿಲ. ಕಿಮರ್ಥಂ ಏತತ್? ಮನೀಷಿತಾಃ ಸಂತಿ ಗೃಹೇಷು ದೇವತಾಃ. ತಥೈವ ವದಂತಿ ಅಸ್ತಿ ಕ್ವ ತೇ ತಪಃ. ಹೇ ವತ್ಸೆ ತವ ತಪಃ ಕೀದೃಶಂ ಕ್ವ ಚ ತಾವಕಂ ವಪುಃ. ತ್ವದೀಯಂ ಶರೀರಂ ಕೀದೃಶಮಸ್ತಿ, ತಪಃ ಕೀದೃಶಮಸ್ತಿ. ಕ್ವ ಕ್ವ ಇತಿ ಯತ್ ಸರ್ವಥಾ ನ ಸಂಗಚ್ಯತೆ ತಾದೃಶಂ ವಿಷಯದ್ವಯಮುಚ್ಯತೆ ಚೇತ್. ಅತ್ರ ಅಸ್ತಿ ಕಿಲ ರಘುವಂಶೆ ಕ್ವ ಸೂರ್ಯಪ್ರಭುವೋ ವಂಶಃ ಕ್ವಚಾಲ್ಪ ವಿಷಯ ಮತಿಃ. ಕಾಳಿದಾಸ ವದತಿ ಆರಂಭೆ ಸೂರ್ಯಪ್ರಭವಃ ವಂಶಃ ಕುತ್ರ ತಥೈವ ಮಮ ಬುದ್ಧಿಃ ಕ್ವ. ಕ್ವ ಕ್ವ ಇತಿ ಶಬ್ದದ್ವಯಮುಚ್ಯತೆ. ನಾಮ ವಿಷಮತ್ವಂ ವರ್ಣ್ಯತೆ. ಏವಮೇವ ತಪಃ ನಾಮ ಕ್ವ. ತಪಃ ಯೇ ಆಚರಂತಿ ದೃಷ್ಟವತಿ ವಾ? ತಪಃ ನಾಮ ಸಾಧಾರಣಂ ನ. ತಪಃ ನಾಮ ಅರಣ್ಯಂ ಗತ್ವಾ ತತ್ರ ಸ್ಥಾತವ್ಯಂ, ಕದಾಚಿತ್ ನಿರಾಹಾರತೆಯ. ನಾಮ ಸ್ವಲ್ಪ ಏವ ಆಹಾರ ಸ್ವೀಕರಣೀಯ, ಕಂದಮೂಲಾದಿಕಂ ಗೃಹೀತವ್ಯಂ, ಅನಂತರಂ ಆಹಾರತ್ಯಾಗಃ ಕರಣೀಯ, ಜಲತ್ಯಾಗಃ ಕರಣೀಯ. ಏವಂ ತಪಸಃ ಆಚರಣಂ ಇತ್ಯುಕ್ತೆ ಸಾಮಾನ್ಯಂ ನ. ತಪಃ ಕ್ವ ತಾವಕಂ ವಪುಃ. ತವ ಶರೀರಂ ಕೀದೃಶಮಸ್ತಿ? ಅತ್ಯಂತಂ ಕೋಮಲಮಸ್ತಿ. ಅತಃ ತಾವಕಂ ವಪುಃ ಕ್ವ ಏತತ್. ಅನಂತರಂ ಏಕಾಂ ಉಪಮಾಂ ದರ್ಶಯತಿ. ಭ್ರಮರಸ್ಯ ಶಿರೀಷಪುಷ್ಪಂ ಯದಸ್ತಿ ತತ್ ಭ್ರಮರಸ್ಯ ಪೇಲವಂ ಪದಂ ಸಹೇತ. ಶಿರೀಷಪುಷ್ಪಂ ಯದಸ್ತಿ ತದತೀವ ಪೇಲವಂ ಶಿರೀಷಪುಷ್ಪಂ. ಪೇಲವಂ ನಾಮ ಕೋಮಲಂ. ಶಿರೀಷಪುಷ್ಪಂ ಯದಸ್ತಿ ತದತೀವ ಕೋಮಲಂ ಭವತಿ. ಪೇಲವಂ ಶಿರೀಷಪುಷ್ಪಂ ಭ್ರಮರಸ್ಯ ಪದಂ ಸಹೇತ. ತಸ್ಯ ಪುಷ್ಪಸ್ಯ ಉಪರಿ ಕದಾಚಿತ್ ಭ್ರಮರಃ ಆಗತ್ಯ ಉಪವಿಶತಿ ಚೇತ್ ತಾದೃಶಪಾದಸ್ಪರ್ಶಂ ತದ್ ಸಹತೆ. ಅತಃ ಭ್ರಮರಸ್ಯ ಪದಂ ಸಹೇತ. ಕಿಂ ಸಹೇತ ಇತಿ ಚೇತ್ ಪೇಲವಮಪಿ ಶಿರೀಷಪುಷ್ಪಂ ಭ್ರಮರಸ್ಯ ಪದಂ ಸಹೇತ. ಕಿಂತು ಪತತ್ರಿಣಃ ಪದಂ ಕಥಂ ಸಹೇತ? ಪತತ್ರಿ ನಾಮ ಪಕ್ಷಿ. ಇದಾनीं ಶಿರೀಷಪುಷ್ಪಮಸ್ತಿ. ಶಿರೀಷಸ್ಯ ಪುಷ್ಪಸ್ಯ ಉಪರಿ ಕಶ್ಚನ ಭೃಂಗಃ ಆಗತ್ಯ ಉಪವಿಶತಿ ಚೇತ್ ಭೃಂಗಸ್ಯ ಭಾರಂ ವಾ ಭೃಂಗಸ್ಯ ಪದಾಘಾತಂ ವಾ ತದ್ ಸೋಢುಂ ಶಕ್ನೋತಿ. किन्तु कश्चन पक्षी आगत्य उपविशति चेत् पक्षिणः पादप्रहारः भवति चेत् शिरीषपुष्पं सोढुं प्रभवति वा? न प्रभवति. एवमेव भवति. सामान्यं किञ्चित् कार्यं चेत् कर्तुं शक्नुयात्, किन्तु तपः इत्युक्ते असामान्यं कार्यमस्ति. अतः तपः क्व तावकं कोमलं वपुः क्व इति माता वदन्ति अस्ति, निवारयन्ति. अतः वाक्यद्वयमस्ति, वाक्यत्रयमेव अस्ति अत्र. मनीषिताः देवताः गृहेषु सन्ति. अस्माकं गृहेषेव अपेक्षिताः देवताः सन्ति. तथैव हे वत्से तव न तपः क्व तावकं वपुः क्व. अनन्तरं पेलवं शिरीषपुष्पं भ्रमरस्य पदं सहेत. पुनः पतत्रिणः पदम् इति अध्याहारः करणीयः. पतत्रिणः पदं न सहेत, निश्चयेन सोढुं न शक्नोति. अतः भवती तपसः कष्टं सोढुं न शक्नोति. अतः तपः मास्तु उ मा. उ इति सम्बोधनं, मा इति निषेधः. तव माता वदन्ती अस्ति उमा इति उक्तवती अस्ति. अतः मनीषिताचार्यगृहेषु
ಮನೀಷಿತಾಃ ಸಂತಿ ಮನೀಷಿತಾಃ ದೇವತಾಃ ಗೃಹೇಷು ಸಂತಿ. ಹೇ ವತ್ಸೆ ತಪಃ ಕ್ವ ತಾವಕಂ ವಪುಃ ಕ್ವ. ಅನಂತರಂ ಪೇಲವಂ ಶಿರೀಷಪುಷ್ಪಂ ಭ್ರಮರಸ್ಯ ಪದಂ ಸಹೇತ ನ ಪುನಃ ಪತತ್ರಿಣಃ ಪದಂ ಸಹೇತ. ಅನ್ವಯ. ಮನೀಷಿತಾಃ ಸಂತಿ ಗೃಹೇಷು ದೇವತಾಃ ತಪಃ ಕ್ವ ವತ್ಸೆ ಕ್ವ ಚ ತಾವಕಂ ವಪುಃ ಪದಂ ಸಹೇತ ಭ್ರಮರಸ್ಯ ಪೇಲವಂ ಶಿರೀಷಪುಷ್ಪಂ ನ ಪುನಃ ಪತತ್ರಿಣಃ ಇತಿ ಧ್ರುವೇಚ್ಛಾಮನುಶಾಸತಿ ಸುತಾಂ ಶಶಾಕಮೇನ ನ ನಿಯಂತುಮುದ್ಯಮಾತ್. ಕ ಈಪ್ಸಿತಾರ್ಥಸ್ಥಿರನಿಶ್ಚಯಂ ಮನಃ ಪಯಶ್ಚ ನಿಮ್ನಾಭಿಮುಖಂ ಪ್ರತೀಪಯೇತ್. ಇತಿ ಧ್ರುವೇಚ್ಛಾಂ ಅನುಶಾಸತಿ ಸುತಾಂ ಶಶಾಕ ಮೇನ ನ ನಿಯಂತುಂ ಉದ್ಯಮಾತ್. ಕಃ ಈಪ್ಸಿತಾರ್ಥಸ್ಥಿರನಿಶ್ಚಯಂ ಮನಃ ಪಯಃ ಚ ನಿಮ್ನಾಭಿಮುಖಂ ಪ್ರತೀಪಯೇತ್. ಇತಿ ಧ್ರುವೇಚ್ಛಾಂ ಸುತಾಂ. ಸುತಾ कीदृशी अस्ति पुत्री इति चेत् ध्रुवेच्छा अस्ति. ध्रुवम इच्छा यस्याः सा ध्रुवेच्छा. तस्या इच्छा इदानीं निश्चिता अस्ति, गन्तव्यमेव इति निश्चयं कृतवती अस्ति. अतः ध्रुवेच्छा अस्ति. ध्रुवेच्छां सुतां मेना उद्यमात् नियन्तुं न शशाक. तपः कर्तुं गच्छामि इति उद्यता अस्ति किल, तस्मात् उद्यमात् तां नियन्तुं, तस्याः नियमनं कर्तुं निवारणं कर्तुं मेना न शशाक, न शक्तवती. अतः उद्यमात् नियन्तुं मेनका न शशाक. किमर्थमिति चेत् सा सुता इदानीं ध्रुवेच्छा अस्ति. ध्रुवेच्छां सुतामम् अनुशासती सती अपि. अनुशासती नाम उपदिशन्ति इत्यर्थः. भिन्नभिन्नप्रकारैः उपदेशं कृतवती अस्ति सा. अनुशासनं कृतवती नाम उपदेशं कृतवती. मा गच्छ, तपः नाम अत्यन्तं कठिनं भवति, क्लेशः भवति, सर्वम् उपदिष्टवती. अतः एवम् अनुशासती अपि उपदिशन्ती अपि उद्यमात् तां नियन्तुं सामेना न शशाक, न शक्तवती. कालिदास एकं वाक्यं योजयति इदानीम्. ईप्सितार्थस्थिरनिश्चयं मनः. अस्माकं मनः तादृशं भवति चेत्, कीदृशम् इति चेत् ईप्सितार्थ अपेक्षितं किञ्चन प्रयोजनम् अस्ति. तद् प्राप्तुम् ईप्सितार्थप्राप्तौ यत् निश्चितमस्ति तादृशं मनः. ईप्सितार्थस्थिरनिश्चयं मनः. ईप्सितम् अपेक्षितम्, अर्थः प्रयोजनम्, अपेक्षितं किञ्चन प्रयोजनमस्ति, तस्मिन् विषये मनः स्थिरतया निश्चितमस्ति चेत् तादृशं मनः कः प्रतीपयितुं शक्नोति? प्रतीपनं प्रत्यागमनं प्रत्यानयनं कर्तुं कः शक्नोति? एकं मनः यदस्ति तथैव निम्नाभिमुखं पयः. पयः निम्नाभिमुखं गच्छति. जलम् उपरि गच्छति वा अधः गच्छति वा? अधः गच्छद् भवति. तादृशं जलं प्रतीपयितुं नाम प्रत्यावर्तयितुम् उपरि यथा गच्छेत् तथा कर्तुं को वा जनः शक्नोति? जलं सर्वदापि अधः एव गच्छति. एवमेव मनः तथा एकवारं निश्चयम् अकरोत् चेत् किमिति ईप्सितार्थः यः अस्ति तस्य प्राप्तौ निश्चयेन अग्रे गच्छति. तादृशं मनः अस्ति चेत् तस्य प्रत्यानयनं को वा कर्तुं शक्नोति? अतः इदानीं पार्वती तु दृढं निर्णयं कृतवती अस्ति, ईश्वरः प्राप्तव्यः एव इति. तादृशीं पार्वतीं
ಬಹು ಪ್ರಯತ್ನೇನಾಪಿ ಮೇನ ನಿಯಂತುಂ ನ ಶಶಾಕ ನಿವಾರಯಿತುಂ ನ ಶಕ್ತ ಇತಿ ತಾತ್ಪರ್ಯ. ಇತಿ ನಾಮ ಏವಂ ಪ್ರಕಾರೇಣ ಧ್ರುವೇಚ್ಛಾಂ ಸುತಾಂ ಮಹತೀಂ ಇಚ್ಛಾಂ ವಹಂತೀಂ ಸುತಾಂ ಪಾರ್ವತೀಂ ಅನುಶಾಸತಿ ಅಪಿ ಉಪದಿಶಂತಿ ಅಪಿ ಮೇನಾ ಉದ್ಯಮಾತ್ ನಿಯಂತುಂ ತಪಸಃ ಉದ್ಯಮಾತ್ ನಿವಾರಯಿತುಂ ನ ಶಶಾಕ. ಅಗ್ರಿಮಂ ವಾಕ್ಯಮಸ್ತಿ ಕಃ ಜನಃ ಈಪ್ಸಿತಾರ್ಥಸ್ಥಿರನಿಶ್ಚಯಂ ಮನಃ. ಈಪ್ಸಿತೆ ಪ್ರಯೋಜನೆ ಸ್ಥಿರಂ ನಿಶ್ಚಯಃ ಯಸ್ಯ ಅಸ್ತಿ ತಾದೃಶಂ ಮನಃ. ಈಪ್ಸಿತಾರ್ಥಸ್ಥಿರನಿಶ್ಚಯಂ ಮನಃ ನಿಮ್ನಾಭಿಮುಖಂ ಪಯಃ ಚ ಕೋ ವಾ ಜನಃ ಪ್ರತೀಪಯೇತ್ ಪ್ರತ್ಯಾವರ್ತಯೇತ್. ಕಃ ಪ್ರತ್ಯಾವರ್ತಯಿತುಂ ಶಕ್ನೋತಿ? ಕೋಪಿ ನ ಶಕ್ನೋತಿ. ಅತಃ ಸ್ವಯಂ ಮಾತಾ ಅಪಿ ಪಾರ್ವತ್ಯಾಃ ಇದಾनीं ನಿರೋಧನಂ ಕರ್ತುಂ ಶಕ್ತಾ ನಾಭವತ್. ನಿಯಂತುಂ ಸಾಪಿ ಸಮರ್ಥ ನಾಭವತ್. ನಿಯಂತುಂ ನ ಶಶಾಕ. ಯತಃ ಸರ್ವೇ ಶಬ್ದಾಃ ಅನಂತರಂ ಇತಿ ಧ್ರುವೇಚ್ಛಾಮನುಶಾಸತಿ ಸುತಾಂ ಶಶಾಕಮೇನ ನ ನಿಯಂತುಮುದ್ಯಮಾತ್ ಕ ಈಪ್ಸಿತಾರ್ಥಸ್ಥಿರನಿಶ್ಚಯಂ ಮನಃ ಪಯಶ್ಚ ನಿಮ್ನಾಭಿಮುಖಂ ಪ್ರತೀಪಯೇತ್. ಕದಾಚಿದಾಸನ್ನ ಸಖೀ ಮುಖೇನ ಸಾ ಮನೋರಥಜ್ಞಂ ಪಿತರಂ ಮನಸ್ವಿನಿ. ಸಾ ತತ್ರ ಯೋಜನೆ. ಕದಾಚಿದಾಸನ್ನ ಸಖೀ ಮುಖೇನ ಸಾ ಮನೋರಥಜ್ಞಂ ಪಿತರಂ ಮನಸ್ವಿನಿ. ಅಯಾಚತಾರಣ್ಯ ನಿವಾಸಮಾತ್ಮನಃ ಫಲೋದಯಾಂತಾಯ ತಪಸ್ಸಮಾಧಯೇ. ಕದಾಚಿತ್ ಆಸನ್ನ ಸಖೀ ಮುಖೇನ ಸಾ ಮನೋರಥಂ ಪಿತರಂ ಮನಸ್ವಿನಿ ಮನೋರಥಜ್ಞಂ ಪಿತರಂ ಮನಸ್ವಿನಿ ಅಯಾಚತ ಅರಣ್ಯ ನಿವಾಸಂ ಆತ್ಮನಃ ಫಲೋದಯಾಂತಾಯ ತಪಸ್ಸಮಾಧಯೇ. ಕದಾಚಿತ್ ಸಾ ಕಿಂ ಕೃತವತಿ ಇತಿ ಚೇತ್ ತಪಸೇ ಗಚ್ಚಾಮಿ ಇತಿ ನಿರ್ಣಯಂ ಕೃತವತಿ, ಮಾತರಂ ಉಕ್ತವತಿ ಅಸ್ತಿ, किन्तु पितुः सकाशादपि अनुमतिः प्राप्तव्या अस्ति. अतः सा कदाचित् आसन्नसखीमुखेन समीपे स्थितायाः सख्याः मुखेन, सखीद्वारा इत्यर्थः, आसन्नसखीमुखेन पितरं सा निवेदितवती. कीदृशं पितरं? सः पितापि एतस्याः मनोरथं जानाति. तादृशं मनोरथं पितरं सा मनस्विनी, सा पार्वती अयाचत, पितरं प्रार्थितवती. पितरं सा अयाचत, प्रार्थितवती. कथं प्रार्थितवती? स्वयं न, सखीमुखेन प्रार्थितवती. मनोरथज्ञं पितरं सा प्रार्थितवती. किं प्रार्थितवती इति चेत् अरण्यनिवासम् आत्मनः, आत्मनः अरण्यनिवासं प्रार्थितवती. अहम् इतः परम् अरण्यं गत्वा तत्र निवासं करिष्यामि इति आत्मनः अरण्यनिवासं पितरं प्रार्थितवती. प्रार्थयते, पृच्छति इत्यादिकं द्विकर्मकं भवति. शिष्यः गुरुं प्रश्नं पृच्छति, कर्मद्वयं भवति. एवमेव पार्वती पितरं प्रार्थयते. किं प्रार्थयते इति चेत् सा इदानीं स्वस्य अरण्यनिवासं प्रार्थयते. पितरं स्वस्य अरण्यनिवासं सा प्रार्थयते. कथम् इति चेत्, कियत्पर्यन्तम् इति चेत् फलोदयांताय तपस्समाधये. अहं फलोदयांताय तपस्समाधये अरण्यवासं करिष्यामि. इत्युक्ते इदानीं गच्छामि चेत् कियत्पर्यन्तम् इति चेत्
ಫಲೋದಯ ಪರ್ಯಂತಮಪಿ ಫಲೋದಯಾಂತಾಯ ಫಲೋದಯ ಭವತಿ ಚೇದೇವ ಮಮ ತಪಸಃ ಅಂತ್ಯಂ ಭವಿಷ್ಯತಿ ಫಲಂ ಕಿಮಿತಿ ಚೇತ್ ಶಿವಸ್ಯ ಪ್ರಾಪ್ತಿಃ ಭವೇತ್ ಅತಃ ಫಲೋದಯಾಂತಾಯ ತಾದೃಶ ತಪಸ್ಸಮಾಧಯೇ ತಪಸ್ಸಮಾಧಿಂ ಕರ್ತುಂ ಅರಣ್ಯವಾಸಃ ಕರಣೀಯಃ ತಾದೃಶ ಅರಣ್ಯವಾಸಂ ಸಾ ಪಿತರಂ ಪ್ರಾರ್ಥಿತವತಿ ಅರಣ್ಯವಾಸಾಯ ಪಿತುಃ ಅನುಮತಿಂ ಪ್ರಾರ್ಥಿತವತಿ ಇತಿ ತಾತ್ಪರ್ಯಂ ಅತಃ ಅನ್ವಯಃ ಏವಂ ಕದಾಚಿತ್ ಆಸನ್ನ ಸಖೀ ಮುಖೇನ ಸಾ ಮನಸ್ವಿನಿ ಪಾರ್ವತಿ ಮನೋರಥಜ್ಞಂ ಪಿತರಂ ಆತ್ಮನಃ ಅರಣ್ಯವಾಸಂ ಕಿಯತಿ ಚೇತ್ ಫಲೋದಯಾಂತಾಯ ತಪಸ್ಸಮಾಧಯೇ ಆತ್ಮನಃ ಅರಣ್ಯನಿವಾಸಂ ಅಯಾಚತ ಸಮಾಪಯಾಮः ಶ್ಲೋಕಂ ಏಕವಾರಂ ಉಕ್ತ್ವಾ ಸಮಾಪಯಾಮः ಕದಾಚಿದಾಸನ್ನ ಸಖೀ ಮುಖೇನ ಸಾ ಮನೋರಥಜ್ಞಂ ಪಿತರಂ ಮನಸ್ವಿನಿ ಅಯಾಚತಾರಣ್ಯನಿವಾಸಮಾತ್ಮನಃ ಫಲೋದಯಾಂತಾಯ ತಪಸ್ಸಮಾಧಯೇ